हा, षोडशोऽध्यायः। एतावत् पुनः एकवारं पुनः स्मारणं कुर्मः, अनन्तरं षोडशाध्यायस्य प्रारम्भं कुर्मः। एतावत् पञ्चदशोऽध्यायपर्यन्तं सप्तमे अध्याये ज्ञानविज्ञानविषयस्य प्रारम्भः कृतः अस्ति। तस्य अन्तः पञ्चदशोऽध्याये भवति। ज्ञानविज्ञान इति विषयः कथम् आगतः? मूलः विषयः अस्ति गीतायाः कर्मयोगः। कर्म तु आचरणीयमेव, प्रत्येकं जनेन कर्म करणीयमेव। यद् नियतं कर्म अस्ति, भगवता दत्तं नियतं कर्म यस्य कृते तद् दत्तमस्ति, तत् कर्म तेन फलाशां त्यक्त्वा करणीयम्। फले अधिकारः नास्ति, कर्मणि एव अधिकारः इति विचिन्त्य तदेव कर्म तु करणीयमेव। यद्यद् नियतं कर्म तस्य कृते यद् निर्धारितमस्ति दायित्वं, यथा संस्कृतभारती मध्ये वयं किं कुर्मः? संस्कृतभारती एकं सङ्घटनमस्ति। सङ्घटनस्य बलं कुत्र अस्ति? कार्यकर्तॄणां बलमेव अस्ति। कार्यं सर्वे सर्वं कुर्वन्ति इति वदामः तर्हि कोऽपि किमपि न करोति। तत्र उत्तमं नियोजनम् आवश्यकमस्ति। कार्यस्य किमपि तु उद्दिष्टं तु भवेदेव, किन्तु केवलम् उद्दिष्टम् अस्ति, उद्दिष्टस्य विषये आसक्ति न भवेत्। उद्दिष्टं तु भवेदेव, उद्दिष्टेन विना एम्, लो एम् इस् ए क्रैम्। एम् तु उत्तमं भवेदेव। तर्हि एम् अस्ति किन्तु तत्र आसक्तिः न भवेत्। मया एतेन उद्दिष्टेन मया एतत् कृतं, तर्हि तस्य सफलता भवेदेव इति आसक्तिः तत्र न भवेत्। किमर्थं? तत्र तस्मिन् फले अस्माकम् अधिकारः नास्ति। सः अधिकारः भगवतः अस्ति। फलं भगवान् ददाति। अस्माभिः यद्यद् अस्माकं हस्ते अस्ति तद् अस्माभिः करणीयम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। तर्हि तत् दैवं पञ्चमम् अस्ति। तत् पूर्वम् अस्माकं यद्यद् हस्ते अस्ति तत् सर्वम् अस्माभिः करणीयम्। यद्यद् नियतमस्ति अस्माकं कृते तद् अस्माभिः करणीयमेव। तद्यदि वयं कर्मः तर्हि फलाशां त्यक्त्वा सः कर्मयोगः आचरणीयः। तर्हि तदर्थम् एकैकं जनस्य कृते एकैकं दायित्वं दद्मः। अन्यथा किं, सर्वे सर्वं कुर्वन्ति इति अर्थः कोऽपि किमपि न करोति, सम्यक् नियोजनं न भवति। यदि सम्यक् नियोजनं कुर्मः प्रत्येकं कार्यस्य, तर्हि कार्यं सम्यक् भवति। प्रत्येकं जनः कस्य उपरि अपि अधिकः भारः अपि न भवति। एकस्य विषये एकं कार्यं दत्तमस्ति, तत् कार्यम् उत्तमं कार्यम् अनुत्तमं कार्यं वा अयोग्यं कार्यम् इति नास्ति। महत्त्वपूर्णं वा अमहत्त्वपूर्णं, किं यस्य महत्त्वम् अधिकं नास्ति तादृशं विभाजनं नास्ति। सर्वाणि कार्याणि समानानि एव। उदाहरणार्थं कोऽपि केवलं मञ्चे उपविश्य किमपि कार्यं करोति, तद् उत्कृष्टं कार्यं। कुत्र ये अधः आसन्दानां व्यवस्थां कुर्वन्ति वा अन्यत् कार्यं कुर्वन्ति, तत् न्यूनं महत्त्वं तादृशं नास्ति। प्रत्येकं कार्यं महत्त्वपूर्णमेव अस्ति। किन्तु यस्य यत्र सामर्थ्यम् अस्ति, यस्य उपयोगिता यत्र अधिका अस्ति, तत्र तस्य योजनं वयं कुर्मः। कोऽपि पाठने उत्तमः अस्ति, तस्य नियोजनं पाठने कुर्मः। कोऽपि सम्पर्के उत्तमः अस्ति, तस्य कृते सम्पर्कप्रमुखदायित्वं दद्मः। कोऽपि प्रचारे प्रचारम् उत्तमरीत्या कर्तुं शक्नोति, तर्हि तस्य कृते प्रचारं प्रमुख इति दायित्वं दद्मः। तादृशम् अस्ति। कोऽपि व्यवस्थायाम् उत्तमं कार्यं करोति, तर्हि व्यवस्था प्रमुखः कुर्मः। कोऽपि लेखा मध्ये उत्तमः अस्ति, तर्हि कोषाध्यक्षं कुर्मः, अकौण्ट्स् मध्ये। तादृशं यस्य सामर्थ्यं यत्र अस्ति, यस्य गुणः यत्र अस्ति, तद् गुणं दृष्ट्वा वयं तस्य कार्यस्य विभाजनं कुर्मः। यथा वयं संस्कृतभारती मध्ये कुर्मः तथैव भगवान् अपि करोति। प्रत्येकं जनस्य कृते एकैकं सामर्थ्यं दत्वा, प्रत्येकं जनस्य किमपि तु कुत्रापि तु कस्मिन् विषये तु सामर्थ्यम् अस्ति एव। विना सामर्थ्यं कोऽपि नास्ति। तत्र एकं सुभाषितमस्ति, सम्यक् न स्मरामि, किन्तु तत्र उक्तमस्ति किल, कि प्रत्येकं जगति एकमपि वस्तु नास्ति यस्य उपयोगः नास्ति।
केवलं कः दुर्लभः योजकः तत्र दुर्लभः तस्य उपयोगः कथं करणीयः तर्हि तथैव प्रत्येकं जनस्य कृते एकं सामर्थ्यं दत्तमेव अस्ति तस्य सामर्थ्यानुगुणं तस्य योजना करणीया तस्य कृते तत् कार्ययोजनं तस्य करणीयं तेन एतद्भवति तथैव भगवता कृतमस्ति तत्र चातुर्वर्णः मया सृष्ट्वा गुणकर्म विभागशः जन्मनः न इति महत्त्वपूर्णमस्ति किन्तु ये गीतां सम्यक् न जानन्ति ते तस्य अर्थस्य अनर्थं कुर्वन्ति तर्हि ब्राह्मणस्य पुत्रः ब्राह्मणः इति नास्ति कोऽपि ब्राह्मणः भवितुमर्हति यस्मिन् एते गुणाः सन्ति तस्य 18 अध्याये प्रत्येकं विभागस्य एकं विभागं जन्म इत्युक्ते जाति इति न स्वीकुर्मः विभाग इति कर्मणा विभागम् इति स्वीकुर्मः तर्हि एते येषाम् ईदृशं सामर्थ्यमस्ति एते गुणाः यत्र दृश्यते ते ब्राह्मणाः जन्मना कोऽपि किमपि कुत्रापि जन्म भवेत् कुत्रापि कस्मिन्नपि देशे भवेत् कस्मिन्नपि ग्रामे भवेत् कस्मिन्नपि गृहे भवेत् तद् न महत्त्वपूर्णं तस्मिन् के गुणाः सन्ति तद् गुणानुगुणं तद् ब्राह्मण्यम् इति अस्ति पुनः एतद् उच्च इति नीच इति भावः अपि नास्ति प्रत्येकं कार्यं महत्त्वपूर्णमेव अस्ति तद् नियतम् अतः तत् कार्यस्य विभाजनं कुरुत् अस्ति कार्यस्य विभाजनं यदि कुर्मः तर्हि एव कार्यं सम्यक् भवति पुनः मम क्रीडाङ्गणे रुचिः एव नास्ति तर्हि मम कृते यदि कैप्टनशिप् ददति अस्माकं सङ्घस्य कथं भवेत् तर्हि मम सामर्थ्यं यत्र अस्ति तत्र मम योजना करणीया इति तदा योजकः तत्र दुर्लभः तर्हि योजकः तु अस्ति एव तर्हि भगवान् स्वयं योजकः दुर्लभः तु भगवान् तु स्वयं योजकः अस्ति तेन एतत् सर्वं कार्यं विभाजितमस्ति प्रत्येकं जनस्य कृते भवान् ब्राह्मण्यम् इत्युक्ते रिसर्च एंड डेवलपमेंट मध्ये कार्यं करोति रिसर्च एंड डेवलपमेंट डिपार्टमेंट R&D डिपार्टमेंट भवान् उत्तमरीत्या नियन्त्रणं कर्तुं शक्नोति भवान् क्षत्रियं भवतु तत्र मैनेजमेंट सर्वत्र पर्चेस मैनेजमेंट सेल्स मैनेजमेंट एतत् सर्वं भवान् यदि वैश्यकर्म सम्यक् कर्तुं शक्नोति गुणः अस्ति भवतः एतत्तु तर्हि भवान् वैश्य कार्यं करोतु इत्युक्ते सेल्स डिपार्टमेंट पर्चेस डिपार्टमेंट मध्ये कार्यं करोतु इति नियोजनम् अत्रापि कुर्वन्ति HR डिपार्टमेंट किं करोति यस्य यत्र उपयुक्तः अस्ति तत्र तस्य योजनां करोति कोऽपि R&D डिपार्टमेंट मध्ये गच्छति इत्युक्ते ब्राह्मणः भवति कोऽपि मैनेजमेंट मध्ये भवति क्षत्रियः भवति कोऽपि तत्र पर्चेस सेल्स मध्ये कार्यं करोति वैश्यः भवति वा अन्यः कर्मकराः सन्ति ते शूद्राः भवन्ति तत् क्षूद्र इति नास्ति शूद्र इति शब्दः अस्ति क्षुद्र इति तेन अस्माकं सम्भ्रमः भवति क्षुद्र इत्युक्ते न्यूनः नीचः तादृशः भावः एव नास्ति तत्र तस्य सामर्थ्यं सेवा वृत्तिमध्ये अस्ति तर्हि सेवाभावः तत्र उत्तमः अस्ति अतः तत् स्किल् अस्ति तत् स्किल् तस्य उपयोगं कृत्वा तेन तत् कार्यं करणीयं यदि कोऽपि इंजिनियर् अस्ति तस्य एकम् उदाहरणं वदामि इंजिनियर् अस्ति अभियन्ता तस्य ज्ञानं बहु अधिकम् अस्ति बहु गणिते अपि सर्वं डिज़ैन् सर्वं कर्तुं शक्नोति किन्तु यदा तस्य गृहे घटिः सम्यक् न भवति तर्हि सः वदति केवलं घटी उद्घाटयतु अनन्तरं तत्र एतत् सर्वम् अस्ति तत् यन्त्रम् अस्ति एतत् सर्वं करोतु इति केवलं सः वदति किन्तु यदि वदामः अरे भवान् करोतु तर्हि तस्य तत् स्किल् नास्ति तर्हि नॉलेज एंड स्किल इट इज डिफरेंट तस्य नॉलेज अस्ति किन्तु स्किल नास्ति अतः परीक्षायामपि विभागद्वयं कृतमस्ति क्लिनिकल नॉलेज एंड क्लिनिकल स्किल्स इत्युक्ते क्लिनिकल नॉलेज इत्युक्ते किं कि शस्त्रक्रिया करणीया अस्ति तर्हि शस्त्रक्रिया कुत्र करणीया कथं करणीया एतत् तत्र केन भवति तस्य किं के परिणामाः भवन्ति कथं करणीयम् इति विषये क्लिनिकल नॉलेज अस्ति किन्तु प्रत्यक्षं यदि वयं कुर्मः तत्र स्किल आवश्यकम् अस्ति क्लिनिकल स्किल क्लिनिकल नॉलेज डिफरेंट क्लिनिकल स्किल डिफरेंट
तर्हि येषां समीपे क्लिनिकल स्किल अस्ति वदामः ते टेक्नीशियन्स् ते टेक्निकली सम्यक् कुर्वन्ति कुत्र किं करणीयं न जानन्ति किन्तु यदा तेषां कृते वयं वदामः कि एतत् उद्घाटयतु अनन्तरं एतत् यत्र स्थापयतु एतत् करोतु अनन्तरम् एतस्य पुनः संयोजनं करोतु तदा ते सम्यक्रीत्या तत् कर्तुं शक्नोति वयमपि इदानीं जानीमः सम्यक् रीत्या अस्माकं तत्र प्रक्षालनं यन्त्रं वाशिङ्ग् मशीन् तत्र किमपि तु दोषः भवति यदि अभियन्ता जानाति कुत्र दोषः अस्ति किन्तु उद्घाट्य तत्र स्किल् तस्य समीपे न स्यात् तद् भिन्नमस्ति अतः ये कर्मकराः शूद्राः शूद्राः तेषां स्किल् अस्ति तत् स्किल् तस्य उपयोगः करणीयः तदर्थं प्रत्येकं जनस्य कृते ईदृशी व्यवस्था भगवता कृतमस्ति तस्य ये न सम्यक् जानन्ति ते तस्य अर्थस्य अनर्थं कुर्वन्ति क्षम्यतां तर्हि तदर्थं यत् नियतं कर्म अस्ति प्रत्येकं जनस्य कृते भगवान् उत्तमः योजकः प्रत्येकं जनस्य स्किल् कुत्र अस्ति केपासिटी कुत्र अस्ति सामर्थ्यं कुत्र अस्ति तं सामर्थ्यं दृष्ट्वा सः तस्य योजनां करोति तर्हि तेन एतत् सर्वं किमपि उच्चनीचभावः एव नास्ति तत् केन आनीतः इति अहं न जानामि मध्ये एव कैः जनैः तत् आनीतं अयोग्यं वयं यद्यद् अयोग्यम् अस्ति तत् त्यजामः तथैव अस्माभिः त्यक्तमपि अत्रापि सर्वे समानः अत्र कोऽपि ज्येष्ठः कोऽपि कनिष्ठः इति नास्ति एव यद् उच्चम् नीचम् इति किमपि नास्ति केवलं कार्यस्य विभाजनं कृतमस्ति सर्वत्र वयं तादृशं कुर्मः न केवलं अत्र व्यवस्थायां यत्र यत्र व्यवस्था अस्ति यन्त्रागारे तादृशं भवति R&D डिपार्ट्मेण्ट् भिन्नं भवति पर्चेस् डिपार्ट्मेण्ट् भिन्नं भवति सेल्स् पर्चेस् डिपार्ट्मेण्ट् भिन्नं भवति कर्मकराः भिन्नाः भवन्ति तादृशं गृहे अपि तादृशं वयं कुर्मः यस्य सामर्थ्यं यत्र अस्ति यस्य वक्तृत्वम् उत्तममस्ति तस्य कृते भाषणस्य अवसरं दद्मः लेखनम् उत्तमम् अस्ति हस्ताक्षरम् उत्तमम् अस्ति तस्य कृते लेखनस्य कार्यं दद्मः एतत् सर्वं वयम् अपि कुर्मः सर्वत्र कुर्मः तत्र शरीरे अपि तादृशमेव अस्ति शरीरे अपि यदि नेत्रं वदति अहं पश्यामि अहं तु सर्वं पश्यामि मम कार्यं ज्येष्ठं कर्णः वदति अरे भवान् अहं न शृणोमि तर्हि भवान् दृष्ट्वा किं करोति न शृणोति केवलं द्रष्टुं शक्नोति ओष्ठस्य कम्पनं वा सर्वं किन्तु किं वदन् अस्ति यदा कर्णः नास्ति कथं ज्ञातुं शक्नोति एतत् सर्वं ते प्रत्येकं जन अवयवस्य वा टिश्युः कृते कार्यं दत्तमस्ति ब्रेन् टिश्यू डिफरेण्ट् अस्ति लङ्ग् टिश्यू डिफरेण्ट् अस्ति लिवर् टिश्यू डिफरेण्ट् अस्ति किड्नी टिश्यू डिफरेण्ट् अस्ति मस्क्युलर् टिश्यू डिफरेण्ट् अस्ति प्रत्येकं कृते एकैकं कार्यं दत्तमस्ति केवलं एषः स्नायुः अस्ति वालण्टरी मसल् पुनः कार्डियाक् मसल् अस्ति तत्र भिन्नता अस्ति तस्य सामर्थ्यम् अस्ति ऑटोमेटिसिटी अतः तस्य योजना तत्र हार्ट् मध्ये कृता अस्ति एतस्य सामर्थ्यम् अधिकम् अस्ति बलम् अधिकम् अस्ति वालण्टरी मसल्स् कृते अतः हार्ट् मसल् ऑटोमेटिसिटी अस्ति किन्तु अधिकं बलं नास्ति तस्य अतः हार्ट् फेल्यूर् वदा भवति तदा किं भवति तस्य सामर्थ्यं न्यूनं भवति किन्तु अत्र एतस्य सामर्थ्यं तु बहु अधिकम् अस्ति अतः किमपि तु उत्तमम् अस्ति किन्तु ऑटोमेटिसिटी इति गुणः नास्ति अतः एतस्य योजना अत्र कृता अस्ति हस्ते कृता अस्ति तर्हि प्रत्येकं तादृशं व्यवस्था करणीया एव तेन एव कार्यं सम्यक् भवति तथा सर्वत्र तद् भवति तथैव अत्र अपि व्यवस्था जातिव्यवस्था इति किमस्ति जाति इत्युक्ते प्रकारः न जन्मना न अस्माकं यदि अहम् इदानीं केवलं वदामि इति न यदि वयम् इतिहासं पश्यामः तर्हि तत्र सर्वम् अस्ति परशुरामः ब्राह्मणगृहे जन्म अभवत् किन्तु अनन्तरं सः क्षत्रियः अभवत् तथा वाल्मीकि कथम् अनन्तरं ऋषिः अभवत् विश्वामित्रः क्षत्रियः आसीत्
अनन्तरं तस्य रूपान्तरं ऋषिमध्ये अभवत्, ब्राह्मणे अभवत्। तर्हि तादृशी समाजव्यवस्था इत्युक्ते कार्यविभाजनं तादृशमस्ति, जन्मना न। तथा तत्रापि क्षत्रियस्य कार्यं राजा राज्यस्य योजना करोति स्म, किन्तु तस्य कृते मन्त्रणा केन करणीया? तर्हि तत्र यः ऋषिः अस्ति, राजर्षि इति वदन्ति, सः तत्र गत्वा मन्त्रणा तेन सह भवति, किं योग्यं किम् अयोग्यम् इति तत्रापि ते वदन्ति एव। ते स्वयं किं मञ्चके स्वयं न उपविशति स्म, ये ऋषयः आसन्, किन्तु ते यत्र राजा सम्यक् न करोति तत्र ताडयति स्म अपि, राजा अपि शृणोति स्म, तादृशी व्यवस्था अस्ति। तर्हि तत्र किमस्ति, यस्य सामर्थ्यं तदैव तस्य कार्यस्य योजना कृता अस्ति, अतः तत् नियतं कर्म इत्युक्ते नियतं कर्म, भगवता नियतं कर्म। मम कृते मम सामर्थ्यं दृष्ट्वा भगवान् तु स्वयम् उत्तमः योजकः दुर्लभः अस्ति, भगवान् स्वयं योजकः अस्ति, तेन मम योजना एतस्मिन् कार्ये कृता अस्ति, अतः एतत् मम कृते दत्तं कार्यं नियतं कर्म मम, तत् कर्म मया करणीयम्। एतत् महत्त्वपूर्णः अस्ति। एषा एव अस्ति गीतायाः सन्देशः। गीतायाः एकः एव सन्देशः अस्ति, भवतः कृते यत् कार्यं भगवता दत्तमस्ति तत् कार्यं भवता करणीयमेव। किन्तु कथं करणीयं? तत्रापि फलाशां त्यक्त्वा निष्कामकर्म करणीयं। तदनन्तरं कर्मणा पृष्ठतया बुद्धिः अस्ति, सा बुद्धिः महत्त्वपूर्णा अस्ति, सा बुद्धिः समबुद्धिः भवेत्। समबुद्धिः इत्युक्ते बुद्धि यत् ब्रह्मतत्त्वं मूलं ब्रह्मतत्त्वं निर्गुणं मूलं ब्रह्मतत्त्वम् अस्ति, तेन सह युक्ता भवेत्। तस्य कृते अहं करोमि ब्रह्मार्पणं ब्रह्म हवि, ब्रह्मणा ब्रह्म ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना। एतद् यदस्ति तत् सर्वत्र ब्रह्म यदि वयं पश्यामः, प्रत्येकं कार्ये ब्रह्म इति पश्यामः, तर्हि ब्रह्माग्नौ ब्रह्म हवि, अग्नि अपि ब्रह्म, हवि अपि ब्रह्म, सर्वं ब्रह्म एव इति भावनया एतत् नियतं कर्म करणीयं। तेन ब्रह्मार्पणमेव भवति, सर्वं ब्रह्म एव भवति इति महत्त्वपूर्णमस्ति। तादृशी बुद्धिः करणीया अस्ति। तर्हि तदर्थम् एतत्तु करणीयं योग्यं, कर्मयोगः आचरणीयः इति एव महत्त्वपूर्णविषयः। तत् करणीयमेव, किन्तु तत् करणीयं तर्हि बुद्धिः युक्ता करणीया इत्युक्ते केन सह युक्ता करणीया, तस्य विषये किमपि तु इन्फर्मेशन् आवश्यकी। अतः तस्य स्वरूपम् आवश्यकं, मूलं स्वरूपं किं, तेन एव ज्ञातुं यदि वयं जानीमः मूलं ब्रह्मतत्त्वं किं, तेन सह वयं स्वं योजयितुं शक्नुमः। युक्ता करणीया बुद्धिः इत्युक्ते बुद्धिः कुत्र युक्ता करणीया तस्य विषये ज्ञानम् आवश्यकम्। अतः भगवान् ज्ञानविज्ञान इति विषयः तत्र भगवता अनीतः, अन्यथा तस्य प्रयोजनं किम्? एतत् कर्मयोगः करणीयः इति उक्त्वा समापनं द्वितीयाध्याये एव समाप्तिः भवति। द्वितीयाध्याये उक्तमस्ति भवता एतत् कर्म करणीयं, बुद्धिः महत्त्वपूर्णा अस्ति, तर्हि तया बुद्ध्या यदि करोति तर्हि तस्य कर्मबन्धनं न भवति इति सर्वं तु तत्र द्वितीयाध्याये तृतीयाध्याये समाप्तं। तर्हि कर्मणा बन्धनं भवति, कर्मविपाकः अस्ति, मुक्तिः न भवति, गमनागमनं भवति, पुनर्जन्म भवति। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय अन्यानि संयाति नवानि देहि, तत्तु भवति एव पुनः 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 पुनः। किन्तु यत् मूलब्रह्मतत्त्वमस्ति तेन एषः ब्रह्मणः यः अंशः बद्धः अस्ति तस्य विमोचनं न भवति, तस्य मेलनं न भवति, तदस्ति मोक्षः। तर्हि मोक्षप्राप्त्यर्थं किम् आवश्यकम्? एतत् सर्वं यदि तर्हि अकर्म विषये यदि वदति कर्म करोमि तर्हि मम बन्धनं भवति, तर्हि तस्य अकर्म भवितुं किं किम् आवश्यकम् एतत् सर्वं वक्तव्यमासीत्। तत्र एतद् उक्तमस्ति, यथा बुद्धिः महत्त्वपूर्णा युक्ता भवति, निष्काम यदि करोति तर्हि तस्य कर्मणा बन्धनं न भवति। किन्तु बुद्धिः युक्ता करणीया इत्युक्ते केन सह? तर्हि तदर्थं ज्ञानविज्ञान इति विषयस्य ज्ञानयोगः तत्र आगतः। तत्र 7मे अध्याये
वदति एतत् सर्वं किमस्ति मूलब्रह्मतत्त्वं किम् एकमेव आसीत् तत्र साम्यावस्थायाम् आसीत् ततः एव प्रकृतेः निर्माणं कथम् अभवत् कल्पस्य प्रारम्भे कल्पान्ते किं भवति पुनः तत्र पञ्चविंशतितत्त्वानि कानि कथं कथम् एतस्य प्रथमं प्रकृतिमध्ये परिवर्तनं कथं कथं भवति प्रथमं बुद्धिः आगच्छति अहङ्कारः आगच्छति मनः आगच्छन्ति पञ्चतन्मात्राः आगच्छन्ति अनन्तरं पञ्चमहाभूतानि आगच्छन्ति निर्जीवसृष्टेः निर्माणं भवति अनन्तरं पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि तस्य सूक्ष्म इन्द्रियाणि एतद् मिलित्वा सजीवसृष्टेः निर्माणं भवति एतत् सर्वं यद् भवति तत् यदि वयं जानीमः सम्यक् रीत्या तेन एव अस्माकं बुद्धिः स्थिरा भवितुम् अर्हति अतः एतत् सर्वं सप्तमे अध्याये प्रारम्भः कृतः तेन उक्तम् अतः तत्र सप्तमे अध्याये वदति अष्टमे अध्याये पुनः कल्पादौ किं कल्पक्षये किं पुनः तत्र एतत् सर्वम् अष्टमे अध्याये पुनः अहमेव सर्वत्र प्रत्येकं शरीरे यत् एतस्य मूल यदि किं यथार्थस्वरूपं यदि वयं न जानीमः तर्हि तत् अशक्यं किमपि तु चिन्तनमेव अशक्यं यदि वयं वैद्यकीय सर्वे जनाः चिन्तयन्ति सर्वम् एतत् कार्यं डिफ्रेण्ट् सिस्टम्स् फिजियोलॉजी मध्ये पठामः अनाटॉमी मध्ये पश्यामः अनाटॉमी मध्ये एकैकम् उद्घाट्य पश्यामः फिजियोलॉजी मध्ये तस्य कार्यं कथं भवति इति पश्यामः अनन्तरं तस्य विकृति कथं भवति इति पैथोलॉजी मध्ये पश्यामः अनन्तरं तस्य उपायम् इति विषये मेडिसिन् सर्जरी मध्ये पश्यामः एतत् सर्वं कुर्मः किन्तु कदा एतत् तत्र यत् चेतना नयति इति वयं न जानीमः तत्र केवलम् एतत् इतः अग्रे वयं वक्तुं शक्नुमः यत् सर्वम् अपरा प्रकृतिमध्ये अस्ति बुद्धिः अपि अपरा प्रकृतिमध्ये अस्ति तत् सर्वं वयं पश्यामः पठामः किन्तु बुद्धेः परे स्थितः अस्ति परा प्रकृति तस्य विषये कुत्रापि मेडिकल सायन्सेस् मध्ये कुत्रापि मेडिकल सायन्स् विस्मरन्तु इंजिनियरिंग फिजिक्स केमिस्ट्री कुत्रापि परा प्रकृतिविषये किमपि ते वक्तुमेव न शक्नुवन्ति किमर्थं तत्तु परे एव अस्ति न तत्र बुद्धिः तथा ज्ञानम् एतत् सर्वम् अपरा प्रकृतिमध्ये प्रकृतेः नियमः अत्र प्रकृतेः बहिः यदस्ति तस्य विषये ते कथं वक्तुं शक्नुवन्ति तत् परा प्रकृतिः अस्ति तस्य विषये वक्तुं भगवान् अत्र आगच्छति अतः सर्वम् एतत् सप्तमे अध्याये अष्टमे अध्याये एतत् सर्वं वदति किन्तु एतत् पुनः किमस्ति एतत् तु बुद्धेः परे अस्ति तर्हि एतत् तु तस्य यत् अस्ति सर्वं ब्रह्मतत्त्वं तस्य विस्तारः मायावादः इति सर्वं यद् अद्वैतम् एतत् सर्वं यदस्ति तत् सर्वं कथमस्ति क्लिष्टकरमस्ति तत् किमस्ति सर्वं बुद्धिगम्यमेव अस्ति तत्र सर्वं रटनम् अभ्यासं चिन्तनम् एतत् सर्वमस्ति सर्वेषां जनानां कृते तत् शक्यमस्ति वा न तर्हि तेषां कृते कोऽपि मार्गः एव नास्ति अतः भगवान् अत्र उत्तमं मार्गमपि दर्शयति नवमे अध्याये भगवान् वदति किं एतत् अस्ति बुद्धिगम्यं सर्वं तत्र ध्यानमार्गेण ये गच्छन्ति ते गच्छेयुः ते केवलं चिन्तनं कृत्वा एव भगवता सह तैः सह सर्वं सम्पर्कं कृत्वा तेन तत् ते सर्वे कुर्युः किन्तु सर्वेषां कृते न शक्यं तदर्थम् एकः मार्गः उत्तमः मार्गः अस्ति सः अस्ति भक्तिमार्गः श्रद्धा विश्वासः मया यद् न दृष्टं वा अहं यद् न द्रष्टुं शक्नोमि तत् नास्ति इति कथम् अहं न पश्यामि अतः तद् नास्ति इति यदि अहं एतावत् अहम् अमेरिकादेशं न गच्छामि अहं स्वयं न दृष्टवान् तत्र किम् अस्ति किं नास्ति तर्हि ट्रम्प् महोदय अहं स्वयं न दृष्टवान् अतः ट्रम्प् महोदय नास्ति वा तथा स्यात् तर्हि कोऽपि वदति तर्हि तस्य उपरि विश्वासः आवश्यकः यदि माता वदति भवान् मम पुत्रः तर्हि पुत्रः किं करोति अरे मया तु न दृष्टं भवत्याः डिलिवरी कदा अभवत् अहं न जानामि मया न दृष्टं तर्हि असत्यमेव न वदति किं वदति वा किं प्रूफ् ददातु सिद्धं करोतु किमपि तु जेनेटिक् ये कृत्वा तद् न आवश्यकं भवति सः वदति माता वदति विश्वासं करोति सा अस्ति श्रद्धा भक्ति तर्हि विश्वासः आवश्यकः श्रद्धा आवश्यकी भगवान्
नास्ति इति न, अहं द्रष्टुं न शक्नोमि, केवलम् अर्जुनः तस्य रूपं द्रष्टुं शक्तवान् विश्वरूपदर्शनं, सः अपि भयभीतः अभवत्, मम भाग्यमस्ति अहं न द्रष्टुं न शक्नोमि, किन्तु तद् नास्ति इति न वदामि, तत् स्वरूपम् अस्ति, तस्य विषये मम श्रद्धा अस्ति, मम भावः अस्ति, ततः भक्ति इति अपि महत्त्वपूर्णः विषयः आगच्छति। तदा तस्य उपमां यदि वयं वदामि रूपकं, तर्हि एकं पुष्पमस्ति सम्यक्, पुष्पे किमस्ति, सौन्दर्यमस्ति, पुष्पे सम्पूर्णं सुगन्धः अपि अस्ति। तर्हि केचन जनाः किं कुर्वन्ति, अनाटोमिस्ट्, अनाटोमिस्ट् किं करोति, तस्य विच्छेदनं करोति, हा, विच्छेदनं कृत्वा अन्य अत्र किं पूकेसरः कति, स्त्रीकेसरः कति, तस्य उत्पत्तिः कथम् अभवत् इति सर्वं विषये सः चिन्तयति। कोऽपि वदति भोः तत्सर्वं तत्र स्थापयतु, अहं तु तस्य सुगन्धं स्वीकरोमि, तस्य नेत्रसुखं स्वीकरोमि, सः अस्ति भक्तिमार्गः। 100% उपमा नास्ति, किन्तु किञ्चित् चिन्तनं तादृशं भवितुम् अर्हति कि एतत् अस्ति, आम खाने से मतलब रखो, पेड़ गिनने से नाही, म्हणून तो आम्रफल खातो मी, झालं त्या आम्रफल कुठल्या बॉटनीत, कुठल्या त्याचे फायलम कुठला, त्याचे हे कुठली काय कुठली, ते मला काही गरज नाही, मी आंबा खातो, मस्तपैकी आनंद घेतो, असं म्हणणारे आहेत ते भक्ती मार्गातले लोक आहेत. परंतु कोणीतरी आंबा पिकवावाच लागेल ना, तरच तो खाऊ शकेल, त्यामुळे ते ज्ञान पण महत्वाचं आहे. तर तज्ज्ञानं यत् करोति तज्ज्ञानमार्गेण, ते तत्र केवलं तस्य विषये चिन्तनं कृत्वा आम्रफलस्य वर्धनं कथं करणीयम्, आम्रवृक्षस्य किं तत्र किम् आवश्यकं, किं पोषकं खत किं जलं कियत् दातव्यम्, एतत् सर्वं विषये सः तज्ञः, किन्तु एकशः केवलं खादितुं द्वयमपि महत्त्वपूर्णमस्ति, एकेन तत् कृतम् अतः द्वयं ते स्वीकर्तुं शक्नोति, पुनः द्वयमपि उत्तमः, ते अपि आनन्दम् अनुभवति, तथैव तत्र सः अस्ति भक्तिमार्गः। तर्हि ज्ञानमार्गः अपि महत्त्वपूर्णः, भक्तिमार्गः अपि महत्त्वपूर्णः, श्रद्धा अपि महत्त्वपूर्णः, अन्यथा केवलम् आम्रफलस्य निर्माणं कृत्वा तत्र स्थापितमस्ति, तस्य यदि आनन्दं न कोऽपि खादति तर्हि किं, तत्र नष्टमेव भवति। तर्हि आनन्दः अपि महत्त्वपूर्णः अस्ति, खादनमपि महत्त्वपूर्णम्, अतः भक्ति अपि महत्त्वपूर्णा अस्ति। भक्तिमार्गेण भगवतः स्मरणं नित्यं चिन्तनं, भगवता मम कृते तद् दत्तमस्ति, अतः भक्तिमार्गः इत्यपि महत्त्वपूर्णः अस्ति। अतः 9मे अध्याये तस्य विषये वदति। पुनः एतत् सर्वं यत् निर्गुणरूपमस्ति तत् अचिन्त्यमस्ति, कथम् एतत् चिन्तनम् आवश्यकं, तर्हि अर्जुनः पृच्छति कि एतत् भवता कः अस्ति अत्र यस्य अवधानं नास्ति, सुलभा भगिनी म्यूट् मध्ये गच्छतु, अन्यः कः, अस्तु सर्वे म्यूट् मध्ये गच्छन्तु, अस्तु तर्हि तस्य कृते अनुभव एतत् किं कुत्र आसीत् इति लिङ्क् भग्ना भवति, अस्तु तर्हि एतत् सर्वं चिन्तनम् अस्ति। 9मे अध्याये भक्तियुक्तं, 10मे अध्याये कुत्र द्रष्टव्यम्, ऐकान् रूपेण, मम ऐकान् रूपेण, प्रतीकरूपेण कुत्र कुत्र द्रष्टुं शक्नोमि इति 10मः अध्यायः, अनन्तरम् 11 अध्यायः, एकनिमिषम्, क्षम्यताम्, तर्हि
हा तर्हि एतत् एकादशे अध्याये प्रत्यक्षं रूपं भवति एतत् सर्वं तु दशमे एकादशे अध्याये भवति पुनः एतत् महत्त्वपूर्णः विषयः आगच्छति भगवान् यत् ज्ञानमार्गिणः श्रेष्ठः वा भक्तिमार्गिणः श्रेष्ठः तदा भगवान् वदति तत्र भेदः एव नास्ति एतत् मार्गः कण्टकरः अस्ति कण्टकेन युक्तः अस्ति क्लेशाय अस्ति अतः एषः मार्गः सुलभः अतः उत्तमः तर्हि भक्तिमार्गः इति सर्वैः जनैः आचरणीयः इति भगवान् द्वादशे अध्याये वदति पुनः तस्य विषये त्रयोदशे अध्याये पुनः ज्ञानविज्ञानविषये प्रथममस्ति क्षराक्षरविचारः सृष्टेः निर्माणम् इति सर्वं यदा सप्तमे अध्याये उक्तमस्ति इदानीं सजीवसृष्टिमध्ये अपि सः एव नियमः यद् यत् पिण्डी तेच ब्रह्माण्डी ब्रह्माण्डी तेच पिण्डी पिण्डी इत्युक्ते शरीरे तत्रापि क्षेत्रक्षेत्रज्ञरूपेण यदस्ति तदपि त्रयोदशे अध्याये समानमेव इति वक्तुं तत्र एव वदति चतुर्दशे अध्याये एतत् सर्वं यदि समानमेव अस्ति तर्हि तत्र विविधता कथं दृश्यते एतस्य विषये चतुर्दशे अध्याये सर्वं वदति तत्र त्रिगुणात्मकाः एते त्रिगुणाः सन्ति तेषां परिणामेन एतत् सर्वं विविधता दृश्यते एता सर्वा विविधता तेन एव दृश्यते इति सर्वं चतुर्दशे अध्याये सर्वम् उक्त्वा अन्तिमं पञ्चदशे अध्याये सर्वं तस्य एव स्वरूपं किं तत्र मूलं स्वरूपं तस्य उपोद्घातं करोति एतत् सर्वं मूलं तत्त्वमेकं तत्र अहमेव सर्वम् अहमेव शरीरे आगच्छामि अहमेव शरीरे स्थित्वा देही भूत्वा देही इति भूत्वा अहमेव तत्र सर्वम् उपभोगं करोमि बद्धः एतत् सर्वं पञ्चदशे अध्याये उक्त्वा तत्र एव सर्वं समाप्तं भवति गीतायाः तत्त्वज्ञानं तत्र समाप्तं किन्तु केचन विषयाः अवशिष्टाः पुनः सर्वम् एतत् सर्वम् अनन्तरं तस्य किं संक्षेपेण सर्वं पुनः एकवारं सारांशरूपेण पुनः किञ्चित् नूतनमपि अष्टादशे अध्याये अत्र अध्यायद्वयम् अस्ति षोडश अध्यायः तथा सप्तदश अध्यायः षोडशे अध्याये एतत् पुनः एकवारं तत्र नवमे अध्याये आसुरीजनाः कथं मम अवहेलनां कुर्वन्ति इति केवलम् उक्तमस्ति अन्यत्र सर्वत्र ये उत्तमाः जनाः ये जानन्ति विद्वांसः ये सज्जनाः तेषां ये ज्ञानिनः तेषामेव वर्णनं सर्वत्र अस्ति पुनः प्रथमं द्वितीय अध्याये पश्यामः स्थितप्रज्ञस्य का भाषा स्थितप्रज्ञः कीदृशः अनन्तरं पुनः मध्ये मध्ये अस्ति पुनः सप्तमे अध्याये अपि अस्ति पुनः त्रयोदशे अध्याये अपि अस्ति ज्ञानस्य यत् लक्षणं किं तर्हि अमानित्वम् अदम्भित्वम् अहिंसा तत्सर्वं तत्र वदति एतत् सर्वं ये सज्जनाः ये विद्वांसः ये भक्तस्य वर्णनं द्वादशे अध्याये अस्ति तत्र ये सर्वे सुराः जनाः उत्तमाः जनाः वा ये भक्ताः वा ये पूर्णतया ज्ञानिनः तेषां विषये सर्वं वर्णनमस्ति किन्तु तादृशं ये न सन्ति तेषां वर्णनं लक्षणानि अन्यत्र न सन्ति केवलं कुत्रचित् तस्य किं केवलं स्पर्शनमस्ति तर्हि तत्र नवमे अध्याये अपि एकस्मिन् श्लोके वदति यत् मम अवहेलनां कुर्वन्ति मम पूजनं न कुर्वन्ति ये असुरी जनाः सन्ति केवलं तत्र अधिकं तत्र न उक्तमस्ति अतः असुरी लक्षणानि कानि किमर्थं सर्वे जनाः ईदृशाः किमर्थं न सन्ति तमोगुणस्य उत्कर्षः येषु भवन्ति ते कथं तेषां वर्तनमस्ति एतत् सर्वं तस्य अधिकं वर्णनं कर्तुं षोडश अध्यायः आगतः तर्हि अत्र दैवी सम्पत्ति तथा असुरी सम्पत्ति दैवासुर सम्पत्ति योगो नाम इति
षोडशोऽध्यायः अस्ति। दैवासुरसम्पद्विभाग, दैव तथा असुर, दैवी संपत्ति तथा असुरी संपत्ति, दैवी संपत् तथा असुरी संपत्, तत्र कः भेदः, एते विभागद्वयं, तस्य विषये एषः अध्यायः अस्ति। एषः अस्ति पार्श्वभूमिः, पृष्ठभूमिः। पृष्ठभूमिः यदि वयं जानीमः तर्हि अस्माकम् अवगमनं सम्यक् भवति। अतः षोडशाध्याये अस्माभिः किम् अत्र द्रष्टव्यमस्ति, एतावत् सर्वं तत्त्वज्ञानं तु समाप्तं। ब्रह्मणः मूलं स्वरूपं किं, ज्ञानं विज्ञानं किम्, एतत् सर्वं समाप्तं पञ्चदशे अध्याये एव। तर्हि तत्र भेदाः किमर्थं दृश्यन्ते, असुरीजनाः कथं, दैवीजनाः कथम्, एतत् सर्वं वर्णनं कृत्वा अनन्तरं तत्रापि के के भेदाः इति सप्तदशे अध्याये पुनः एतस्मिन् विषये एव वदति। तर्हि अध्यायद्वयम्, अत्र प्रथमं अत्र भेदाः के आणि पुनः किमर्थं ते भेदाः इति विषये सप्तदशे अध्याये एवं जनानां प्रकारां वयं पश्यामः। दैवी जनान् पश्यामः, असुरीं जनान् पश्यामः। षोडशे अध्याये प्रथमं तेषां भेदं पश्यामः, अनन्तरं भेदः किमर्थं भवति, कति प्रकाराः सन्ति, तदर्थं सप्तदशे अध्याये पश्यामः, अनन्तरं समारोपः अष्टादशे अध्याये। तर्हि अत्र सुलभमस्ति, अधिकं किमपि नास्ति। तर्हि प्रथमः श्लोकः, श्रीभगवान् उवाच, अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः, दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्, अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनम्, दया भूतेष्वलोलुप्त्वं मार्दवं रिरचापलम्, तेजक्षमा धृतिर्शौचम् अद्रोहो नातिमानिता, भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। श्लोकत्रयमस्ति, तत्र षड्विंशतिः गुणाः उक्ताः सन्ति। यथा त्रयोदशे अध्याये ज्ञानं येन प्राप्तमस्ति, ज्ञानिनः जनस्य कति गुणाः, 20 गुणाः तत्र उक्ताः सन्ति। अत्र 26 गुणाः उक्ताः सन्ति। ये उत्तमाः जनाः सन्ति तेषां एतस्मिन् दैवी सम्पत् येन प्राप्तमस्ति। तर्हि अत्र यदि वयम् अन्वयं पश्यामः तर्हि हे भारत, दैवीं सम्पदम्, अत्र वाक्यमेकमेव अस्ति। श्लोके त्रिषु श्लोकेषु मिलित्वा एकमेव वाक्यमस्ति, अन्ये सर्वे गुणाः सन्ति। तर्हि क्रियापदं किम्, अत्र वाक्ये क्रियापदमस्ति भवन्ति। किं भवन्ति, एते गुणाः भवन्ति, कस्य भवन्ति, तर्हि यदि अत्र वयं पश्यामः सर्वे गुणाः, तत्र केवलं आवली अस्ति कति गुणाः इति, किन्तु अस्ति किं, प्रथमं भवन्ति इति क्रियापदं। तर्हि कर्तृपदं किं, कर्तृपदम् एते गुणाः, सर्वं कर्तृपदमेव। ते गुणाः सर्वे प्रथमाविभक्तिमध्ये यद्यदस्ति तत् सर्वं अस्ति कर्तृपदं। तर्हि एतत् सर्वं एतत् भवन्ति, किं किं भवन्ति, पुनः कस्य भवन्ति, तत्रापि दैवी यत् दैवी सम्पदम् अभिजातस्य भवन्ति इति पश्यामः। प्रथमं, हे भारत, दैवीं सम्पदम् अभिजातस्य, अभिजातस्य इत्युक्ते येन प्राप्तमस्ति, अभिमुखीय उत्पन्नस्य, यस्य दैवी सम्पत्ति अस्ति तस्य इति प्रथमं। तर्हि हे भारत संबोधनं, दैवीं सम्पदम् अभिजातस्य एते भवन्ति, किं किं भवन्ति। तर्हि तत्र अभयं, भयं नास्ति, सत्त्वसंशुद्धिः, नित्यं सत्त्वस्थ अंतःकरणस्य निर्मलता, सत्त्वमस्ति सर्वत्र, ज्ञानयोगव्यवस्थितिः, किं किमस्ति, प्रथम दैवी सम्पदम् अभिजातस्य अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः, एतस्य अर्थद्वयं कृतमस्ति।
केचन जनाः किं वदन्ति योग इति कर्मयोगः, ज्ञान इति ज्ञानयोगः, एतस्य समन्वयं ये सम्यक् रीत्या कर्तुं शक्नुवन्ति तेषां ज्ञानमपि अस्ति, ज्ञानेन ज्ञानमूलकं भक्तिप्रधान कर्मयोगं ये आचरन्ति ते ज्ञानयोगव्यवस्थितिः। तर्हि ज्ञानयोगस्य तथा कर्मयोगस्य उत्तमरीत्या योजनं ये कुर्वन्ति, समन्वयं ये कुर्वन्ति, तादृश ज्ञानयोगव्यवस्थितिः। भिन्नः अर्थः अपि स्वीकृतः कैः। तद् ज्ञानम् इत्युक्ते चिन्तनं, ध्यान इत्युक्ते पतञ्जलिमार्गेण यत् योगे यत् उक्तमस्ति, पतञ्जलियोगे तत् ज्ञानयोगः। तत्र तत्र तेन कसं दातु छत्री क्षम्यताम्। अस्तु, तर्हि एतत् ज्ञानयोगव्यवस्थितिः। तत्र ध्यानेन एतत् सर्वं योग इति सर्वं सम्यक् रीत्या तत्र स्थातव्यम् इति। ध्यानेन ज्ञानं योगसाधनाम् इति केचन चिन्तयन्ति, तत् तादृशः अपि अर्थः, किन्तु संयुक्तिकः अर्थः अस्ति कर्मयोगः तथा ज्ञानयोगस्य समुच्चयं सम्यक् रीत्या कृत्वा ये कार्यं कुर्वन्ति इत्युक्ते बुद्धिस्ति ज्ञानमूलकं भक्तिप्रधानं कर्मयोगः ये आचरन्ति तादृशं यदि वयं चिन्तयामः सम्यक् भवति। ज्ञानयोगव्यवस्थितिः। दानं, ये दानं दातारः सन्ति। दमः इत्युक्ते नियन्त्रणं, दानं दमः, सर्वत्र नियन्त्रणमस्ति, इन्द्रियाणां नियन्त्रणं। दानं दमश्च यज्ञश्च, यज्ञः अपि करणीयः। कर्म सर्वे यज्ञ इत्युक्ते सर्वं काम्ययज्ञः एव न, सर्वं यज्ञः सृष्टेः नियन्त्रणं भवेत् अतः ते कुर्वन्ति। स्वाध्यायः, स्वस्य अध्ययनं नित्यं स्वाध्यायः, स्वस्य विषये आत्मनः विषये चिन्तनम् इति स्वाध्यायः। इन्द्रियनिग्रहः यागः स्वाध्याय वेदाध्ययनं भगवता स्वरूपस्य ज्ञानम् अध्ययनम् एतत् सर्वं स्वाध्यायः। तपः अपि तपश्चर्या अपि आवश्यकी अस्ति। एतत् सर्वं नियमानां पालनम् इति तपः, नियमानां पालनं नित्यं, तर्हि तपः। आर्जवम् इत्युक्ते रुजुत्वं, सरलता, छक्के पंजे नसलेला सरलता, आर्जवम्। अहिंसा महत्वपूर्ण अस्ति। विनाकारणं कस्यापि हिंसा न करणीया, किन्तु यदि हततायिनः सन्ति तेषां कृते हिंसा आवश्यकी। अहिंसायाः रक्षणार्थं हिंसा करणीया भवति तर्हि करणीया, किन्तु अन्यत्र विनाकारणं हिंसा न करणीया। अतः अहिंसा, पीडावर्जनं, कस्य कृते पीडा भवेत् इति हेतुना यत् क्रियते तद् हिंसा, तद् न करणीयम्। अहिंसा। सत्यं, नित्यं सत्यं तु महत्वपूर्णं, यथार्थकथनम् असत्यं न वदति। अक्रोधः, शिरसि इमं कार्यकर्ता कथं भवेत्, शिरसि इमं, जिह्वायां शर्करा, पादौ चक्रं, तादृशं कार्यकर्ता भवेत्। तर्हि अक्रोधः, शिरसि हिमं स्थाप्य। त्यागः, समयत्यागः, धनत्यागः, तनत्यागः सर्वं करणीयं भवति। त्यागः, समर्पणं। शान्तिः, मनश्शान्तिः अपि आवश्यकी अस्ति। मनः चञ्चलं न भवेत्, शान्ति, उपशमः। अपैशुनम् इत्युक्ते दुष्टता न भवेत्। तत्र सर्वत्र पैशुनम् इत्युक्ते दुष्टता,
वा कस्यचित् कस्मिन्नपि विषये वैरभावः तादृशं न भवेत्। कस्यापि निन्दा नालस्ति न करणीया, एतत् सर्वम् अपैशुनम् इति अर्थे अस्ति। अपैशुनम् तस्य सर्वेषां कृते समभावः, कस्यापि कृते तस्य निन्दाम् अपमानम् एतत् सर्वं न करणीयम् इति अस्ति अपैशुनम्। न पैशुनं तस्य पैशुनम् इत्युक्ते अर्थः तत्र निन्दा नालस्ति इति अर्थेन अस्ति कस्यापि। तर्हि अपैशुनम् इत्युक्ते कस्यापि कृते एषः स्वभावः न भवेत् इति अर्थे वयं स्वीकुर्मः। अनन्तरं सत्यं, त्यागः, शान्तिः, अपैशुनं, भूतेषु दया, तर प्राणिमात्रेषु दया अपि महत्त्वपूर्णा अस्ति। अलोलुप्त्वम्, अलोलुप्त्वम् इत्युक्ते तत्र कुत्रचित् कुत्रापि आसक्तिः न भवेत्। अलोलुप्त्वं म्हणजे इन्द्रियविषयाः, इन्द्रियाणां तत्र आसक्तिः न भवेत्। इन्द्रियविषयेषु वैराग्यं भवेत्। तृष्णाशून्यत्वम् इति अत्र उक्तमस्ति। मार्दवं, मार्दवं मृदुस्वभावः भवेत्, मार्दवं भवेत्, कठोरं न भवेत्, क्रौर्यं न भवेत्। रीहि, रीहि इत्युक्ते लज्जा, लज्जा न भवेत्। कस्य कृते किमपि तु अयोग्यं करोति तस्य विषये लज्जा भवेत्। अयोग्यं न करणीयम्। अतः री, योग्यं किम् अयोग्यं किम् इति विषये चिन्तनं कृत्वा यदि वयं शास्त्रानुगुणम् आचरणं नास्ति तर्हि तस्य विषये लज्जा भवेत् एव। अयोग्यं करोमि तर्हि तस्य कृते लज्जा, अतः लज्जा, री इति लज्जा। अचापलम्, अचाञ्चल्यम्, अचापलम् इत्युक्ते तत्र स्थिरता भवेत्। अन्य कुत्रचित् किमपि सततं किमपि तु करोति तादृशं न भवेत्, स्थिरता भवेत्। विचारस्यापि स्थिरता भवेत्, अन्यथा एकस्मिन् समये एकः विचारः, तेन विचारेण काचित् कृतिः, अन्य अनुक्षणं द्वितीयं विचारः, द्वितीया कृतिः, तादृशम् अस्थिरता न भवेत्। अचापलम्, स्थिरता भवेत्। वर्तने स्थिरता, चिन्तने स्थिरता भवेत्। तेजः, तेज भवेत्, प्रागल्यं, तेज सामर्थ्यम् इति भवेत् एव। क्षमा, तर्हि तत्र क्षमाशीलता अपि भवेत् सर्वेषां कृते इति। सहनशीलता इति अपि भवेत्। धृतिः इत्युक्ते धैर्यं भवेत्। यद् निर्णयः कृतः अस्ति तस्य विषये धारणा भवेत्, सम्यक् रीत्या तत् करणीयमिति। शौचं, शुद्धिः, शुद्धिः सम्यक् भवेत्, सर्वं पवित्रं भवेत् यद् यत् कुर्मः तत्। अद्रोहः, कस्यापि द्रोहः न करणीयः, तस्य विपरीतं चिन्तनं, तस्य विषये अपकारचिन्तनभावः न भवेत्। चिन्तन अभावः भवेत्। कस्यापि कृते अपकारं कर्तुं चिन्तनं न भवेत्, तादृशमस्ति अद्रोहः। कस्य कृते अपि द्रोहः न भवेत्। यथा पाकिस्तानदेशः करोति, द्रोहं करोति अस्माकं कृते नित्यं, तेषां मनसि अस्माकं विषये प्रीतिः एव नास्ति। भारतीय ये अन्यजनाः ये मुस्लिमाः न सन्ति, तेषां विषये तेषां मनसि प्रीतिः कदापि नास्ति। तर्हि तादृशम् एतत् अद्रोहः न भवेत्। अस्माकं संस्कृतिः तादृशं न पाठयति। अस्माकं सर्वेषां कृते सर्वेषु भूतेषु समानता, चिन्तनं, प्रीतिः, वसुदैव कुटुम्बकम् इति अस्माकं चिन्तनमस्ति। न अतिमानिता, अतिमानवर्जनम्, मानवर्जनम्, अतिमानित न करणीयं। मम कृते एतद् आवश्यकं, मम सत्कारः, मम एतत् सर्वं, मम महत्त्वम्, एतत् सर्वं यत् अस्ति तर्हि तद् न भवेत्। अतिमानता, अतिमानिता, अतिमानिता मोठेपणाचा अभाव, सगळं माझं माझं मोठेपण नाही। च इति षड्विंशतिः सन्ति गुणाः, ते असुरी संपत्तेः गुणाः सन्ति। तर्हि अत्र सर्वं तत्र समासाः अपि सन्ति। अभयं न भयं, न तत्पुरुषः,
सत्त्वसंशुद्धिः सत्त्वस्य संशुद्धिः सत्त्वसंशुद्धिः षष्ठी तत्पुरुषः ज्ञानयोगव्यवस्थितिः ज्ञानस्य योगः ज्ञानयोगः ज्ञानयोगे व्यवस्थितिः इति सप्तमी तत्पुरुषः किन्तु अत्र एतदपि शक्यमस्ति ज्ञानं च योगः च इति द्वन्द्वं कृत्वा अपि शक्यमस्ति तत्र यथा उक्तमस्ति विवक्षा का तादृशं विग्रहवाक्यं शक्यम् अहिंसा न हिंसा इति अहिंसा नये तत्पुरुषः अत्र पश्यन्तु नये तत्पुरुषः किमर्थम् अत्र नये बहुव्रीहि किमर्थं न तर्हि अत्र पश्यन्तु अहिंसा इति एक स्त्रीलिङ्गे रूपमस्ति एकमेव रूपमस्ति तस्य कस्यापि विशेषणं न भवति अतः नये तत्पुरुषः हिंसा न इति केवलम् अहिंसा अतः अहिंसा तस्य कस्यापि विशेषणं न भवति संज्ञा भवति एतत् अतः नये तत्पुरुषः अपैशुनं न पैशुनं नये तत्पुरुषः अलोलुप्त्वम् अत्र सर्वत्र नये तत्पुरुषः अस्ति विशेषणं नास्ति इति कारणेन अचापलं न चापलम् अद्रोहः न द्रोहः सर्वत्र नये तत्पुरुषः समासः अस्ति विशेषणं नास्ति एतद् गुणः अस्ति गुणं वक्तमस्ति एतद् एषः गुणः पुनः तत्र कृदन्ते भयः शद्दी ज्ञानं तत्र पश्यन्तु योगः व्यवस्थितिः दानं कुत्रचित् ल्युट् प्रत्ययः कुत्रचित् तीन् प्रत्ययः कुत्रचित् घय प्रत्ययः एते सर्वे संज्ञायाः निर्माणं कुर्वन्ति अकर्तरि संज्ञायां कर्तृपदं न भवति किन्तु संज्ञा भवति कर्तृकारकं न भवति यथा पच धातु पाचकः इति कर्तरि भवति कर्तरि तर्हि कर्तृपदं भवति न तेन गायकः नायकः एतत् सर्वं कर्तृपदं से निर्माणं कुर्वन्ति किन्तु कर्तरि संज्ञायाम् इत्यपि सूत्रमस्ति तेनापि एते सर्वे प्रत्ययाः घय प्रत्ययः तीन् प्रत्ययः ल्युट् प्रत्ययः एते सर्वे प्रत्ययाः तदर्थं सन्ति तीन् अपि भक्ति शक्ति तत् तीन् प्रत्ययः अपि शुद्धिः ल्युडन्तं सर्वं ल्युट् प्रत्ययः एते सर्वे घय प्रत्ययः तस्य भावः इति सर्वं यदि वयं क्रियापदस्य विभजनं विभज्य प्रयोगं कुर्मः तत्र घय प्रत्ययः अपि अस्ति ल्युट् प्रत्ययः अपि अस्ति एतत् सर्वं एते सर्वे प्रत्ययाः अकर्तरि संज्ञायां मध्ये सन्ति ते सर्वे अत्र सन्ति दमः क्रोधः त्यागः शान्तिः भूतेषु यदि वयं तस्य अध्ययनं कुर्मः तर्हि वयम् अत्र भेदं ज्ञातुं शक्नुमः घय प्रत्ययान्त नित्यं पुल्लिङ्गे एव भवति एतद् महत्त्वपूर्णमस्ति पश्यन्तु क्रोधः तो क्रोधः त्यागः दमः तो दमः इति सर्वं घय ये पुल्लिङ्गे सन्ति योगः युज धातु घय प्रत्ययः सर्वे पुल्लिङ्गे सन्ति तीन प्रत्ययान्तं स्त्रीलिङ्गे एव भवन्ति सर्वे शक्ति बुद्धि शान्ति धृति सर्वे तीन प्रत्ययाः स्त्रीलिङ्गे भवन्ति ल्युट् प्रत्ययः सर्वे नपुंसकलिङ्गे भवन्ति तर्हि दानं ज्ञानम् एतत् सर्वं यदस्ति नपुंसकलिङ्गे एतद् वयम् अत्र ज्ञातुं शक्नुमः घय प्रत्ययान्तं सर्वं नित्यं पुल्लिङ्गे भवति ल्युट् प्रत्ययान्तं नित्यं नपुंसकलिङ्गे भवति तीन् प्रत्ययान्तं नित्यं स्त्रीलिङ्गे भवति एते सर्वे संज्ञानां निर्माणं कुर्वन्ति अकर्तरि संज्ञायाम् एते सर्वे शब्दाः तत्र व्याकरणदृष्ट्या महत्त्वपूर्णः अतः अत्र सन्ति समासाः अपि सन्ति नये तत्पुरुषस्य समासस्य अधिकानि उदाहरणानि अत्र सन्ति नमो नमः महोदय क्षम्यतां महोदय अत्र एव मम एक शङ्का निरसनं कृपया करोतु नय तत्पुरुष एवं नय बहुव्रीहि एते किञ्चित् भेदः अस्ति खलु भवान् इदानीम् उक्तवान् एते सर्वे विशेषणाः न सन्ति तत्कारणे ते सर्वे नय तत्पुरुषः अस्ति किल नय तत्पुरुषः अस्ति नय तत्पुरुषे तत्र ते केवल अस्ति मतलब विशेषणः नास्ति तत्र तदेकं
तद् किं वदामि, एकः गुणः। द्वितीयः किमस्ति, तत्पुरुष तथा बहुव्रीमध्ये कः भेदः, मूलभेदः कः? हा, अन्यत् उद्दिष्ट अस्ति बहुव्रीहि अन्यपदप्रधानमिति बहुव्रीहि भवति, अन्यपद। आम् उत्तरपदं आम् प्रधानमिति तत्पुरुषः भवति। यदि वयम् अत्र पश्यामः, भयम् अस्ति भयं नास्ति इति शक्यमस्ति वक्तुं। तर्हि आम् शब्दः आम् महत्त्वपूर्णः अस्ति। उत्तरपदं न भयम् इति अभयम्। तर्हि उत्तरपदप्रधानम् अस्ति। केवलम् एकं क्रियापदं योजयामः तेन शक्यमस्ति। आम् बहुव्रीहिमध्ये यदि वयं गजाननम् इति स्वीकुर्मः, गजस्य आननमिव, गजस्य आननं यस्य सः। गजाननः गच्छति, तर्हि गजः गच्छति वा आननं गच्छति? न, किञ्चित् अन्यत् कोऽपि। अन्यपदमहत्त्वं आमाम् प्रधानम्, अन्यपदप्रधानम् इति बहुव्रीहि। आमाम्। तर नय तत्पुरुष तथा नय बहुव्रीहि मध्ये कः भेदः इति महत्त्वपूर्णः विषयः। तादृशं वयं यदि चिन्तनं कुर्मः, अत्र पूर्वपदम् उपयुज्य क्रियापदस्य योजना करणीया, उत्तरपदस्य योजनां कृत्वा क्रियापदस्य योजना करणीया। शक्यं भवति वा पश्यामः। आमामां, सुलभं, सत्यम्। एतत् ज्ञानेश्वर महाराज उक्तवान् किं, भाष्यकारात् वाट पुसतु। तत् भवान् भाष्यकारः अस्ति अस्माकं तत् अस्माकम् अभ्यासे यदा यथा मम शङ्का निवारणार्थं मया किं चिन्तनं कृतं तदेव। तस्य भवतां परिश्रमं तु अस्ति निश्चितं, वयं रेडिमेड् खाद्यं स्वीकुर्मः। न, तदर्थं स्वचिन्तनमपि आवश्यकमेव भवति, अन्यथा अवगमनं न शक्यं। स्वचिन्तनं कुर्मः एव। केवलं मार्गं दर्शयामि, एतेन मार्गेण गच्छन्तु, किन्तु स्वयं गन्तव्यमेव अस्ति। यदि केवलं महोदय, इदानीं भवान् एतत् स्पष्टं कृत्वा, नय तत्पुरुष नय बहुव्रीहि, एतद्दृष्टि अहं प्रथमवारम् एवं शृणोमि। बहु सम्यक् अस्ति। तत्र अस्माकं तृतीयभागे अस्ति समासः। किञ्चित् अत्र मनोरञ्जनमपि करोमि, कदापि तत् विस्मरणं न भवति। पूर्वपदं तत्पुरुष अव्ययीभावः बहुव्रीहि, कः भेदः, पूर्वपद उत्तरपदं। यथा कुटुम्बे यदि कपल् अस्ति, तत्र पुरुषः तथा पत्नी, पुरुष इति पूर्वपदं, पत्नी इति उत्तरपदं। यस्मिन् संसारे पत्नी डॉमिनेंट अस्ति निर्णयं कर्तुं, तर्हि तत् न तत्पुरुषः, उत्तरपदप्रधानम्। यदि पुरुषः डॉमिनेंट अस्ति तर्हि तत् किं भवति, अव्ययीभावः। तर्हि यदि कोऽपि शरणागतिं न स्वीकरोति, द्वयमपि डॉमिनेंट अस्ति, तदा किं भवति, द्वन्द्वयुद्धमेव भवति। तत्र द्वन्द्वो एव भवति। पुनः द्वयमपि किमपि नित्यं कोलाहलं कुर्वन्ति, तर्हि ये प्रतिवेशिनः सन्ति किञ्चित् कालपर्यन्तं शृण्वन्ति, अनन्तरम् एतेषां तु नित्यमेव अस्ति इति उक्त्वा तत्र ध्यानमेव न ददति, अन्यत्र ध्यानं ददति, तदा तु बहुव्रीहि भवति। बहुव्रीहि तु स्थायी भावाः सन्ति खलु। एतत् कथं ज्ञातव्यं? तर्हि एकः प्रश्नः उपस्थितः करणीयः। तर्हि बालकः अस्ति, कस्मिन् पाठशालायां गच्छेत् इति चिन्तनं कुर्मः।
तर्हि पति वदति अस्मिन् पाठशाला अवश्य अस्मिन् पाठशालां पठेत्, पत्नी वदति अस्मिन् पाठशालां पश्येत्, वयं निर्णयं पश्यामः बालकः कुत्र पठति तर्हि कः डामिनेण्ट् इति ज्ञातुं शक्नुमः। वा द्वितीयं किं, तर्हि बालकः कुत्रापि न गच्छति, तत् कलहः एव भवति, तत् द्वन्द्वः भवति पाठशालायां, तर्हि निर्णयः एव न भवति। पुनः तृतीयं किं भवति, सः बालकः चिन्तयति माता एतद् वदति, पिता एतद् वदति, भवेत् तत्र अहं तु एतस्मिन्नेव पाठशालां गच्छामि, एतस्मिन्नेव पाठशालां बहुप्रियः भवति। तद् बहुप्रियः भवति। आमामाम्, उत्तमम् उत्तमम्। मनोरञ्जनात्मकं। सम्यक् सम्यक् अस्ति महोदय। महोदय, आता कुठलाही समास आम्ही विसरणार नाही. नित्यं तत्र किं ठासून भरल्यासारखं ते. खुंटा बळकट झाला आमचा समासाचा. अहो खूप कन्फ्युजन व्हायचं परीक्षेमध्ये, ते मला तर अगदी म्हणजे इतकं हे व्हायचं की हा काय आहे, तत्पुरुष का बहुव्रीही, तत्पुरुष का बहुव्रीही. आता हा अगदी म्हणजे सरळ अनालिसिस आहे. उत्तर पद प्रधानम आणि अन्य पद कथं प्रधानम. ज्ञातव्यम् उत्तरपद प्रधानं वा पूर्वपद प्रधानम्, एकं क्रियापदं योजयामः, वाक्ये उपयोगं कुर्मः। सीता पति गच्छति, सीता गच्छति वा पति गच्छति? सीता न गच्छति, सीताया सम्बन्धः एव नास्ति, पति एव गच्छति, सीतायाः पतिः गच्छति, महत्त्वपूर्णं पतिः अस्ति, तर्हि उत्तरपदप्रधानमिति भवति। तथा गजानन इति वा चक्रपाणि, चक्रं गच्छति वा पाणि गच्छति वा? चक्रपाणि गच्छति, तर्हि अन्यपद प्रधानं बहुव्रीहि। तादृशं क्रियापद वाक्ये किमपि तु योजयित्वा वयं ज्ञातुं शक्नुमः। पुनः बहुव्रीहि अपि भवितुमर्हति, तत्पुरुषः अपि भवितुमर्हति, तत्र एतत् सर्वम् अस्ति। अस्तु, धन्यवाद महोदय, धन्यवाद। एतेन चिन्तनेन सङ्कल्पना स्पष्टा भवति, आणि यदा सङ्कल्पना स्पष्टा भवति तर्हि नित्यं तत् स्मरणे तिष्ठति। अन्यथा बहुवारं यदि वयं पठामः शक्यं न भवति। सङ्कल्पना यावत् स्पष्टा न भवति तावत् तत्र स्मरणे कदापि न तिष्ठति। अस्तु, तर्हि एते सर्वे एतानि सर्वाणि लक्षणानि कस्य, ये दैवी सम्पत् अस्ति, दैवी सम्पत् येषां सन्ति तेषाम् एते गुणाः सन्ति, 26 गुणाः। इदानीं सः किं वदति, असुरप्रकृतिविषये वदामि। दम्भो दर्पो विमानस्य, क्रोधः पारुष्यमेव च, अज्ञानं चाभिजातस्य, पार्थः सम्पदमासुरीम्। तत्र एते गुणाः असुरी सम्पत् यस्य अस्ति सः कथं भवति, तर्हि हे पार्थ, आसुरीं सम्पदम् अभिजातस्य इत्युक्ते येन प्राप्तमस्ति, आसुरी सम्पत्ति येन प्राप्ता अस्ति, सः कीदृशः, तस्य किं किं भवति, तर्हि अत्रापि भवन्ति इति क्रियापदम्। तर्हि हे पार्थ, आसुरीं सम्पदम् अभिजातस्य, येन आसुरी सम्पत् स्वीकृतमस्ति, तस्य दम्भः भवति, ढोंग, दम्भ इत्युक्ते ढोंग, दर्पः गर्व, अभिमानः अहमेव इति अभिमानः, क्रोधः, पारुष्यं कठोरता, पारुष्यम् इत्युक्ते कठोर अस्ति सः, मृदुता नास्ति तस्य, सर्वेषां समीपे ओ इति तस्य अस्ति, पारुष्यं इत्युक्ते कठोरता। अज्ञानं, ज्ञानमेव नास्ति, एतत् भगवता ज्ञानम्, एतत् सर्वं तस्य अस्ति। अग्रे पुनः एतत् सर्वं किञ्चित् उक्तमस्ति, अधिकं न उक्तं, तस्य विषये अधिकं वक्तव्यमस्ति, किन्तु अत्र केवलं द्वयोर्मध्ये भेदं वदति।
दैवीं सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव। अत्र किं दैवी संपत् तथा असुरी संपद् यद् अस्ति तेन किं भवति? यस्य दैवी संपद् अस्ति तस्य कृते मोक्षः। दैवीं पाण्डव दैवी संपत् विमोक्षाय भवति। यस्य दैवी संपत् यस्य अस्ति तस्य किं भवति? दैवी संपत् विमोक्षाय एव अस्ति। विमोक्षं मोक्षप्राप्तिं कारयति दैवी संपत्। आसुरी निबन्धाय आसुरी प्रवृत्ति अस्ति तर्हि बन्धने भवति। निबन्धकस्य क्षेत्रज्ञस्य तस्य शरीरे यः क्षेत्रज्ञः अस्ति तस्य बन्धनमेव भवति, मुक्तता न भवति। किन्तु भवान् मा शुचः। अतः मा शुचः इति लुङ् लकारे अस्ति मध्ये, भवान् चिन्तनं मा करोतु। किमर्थं म्हणजे एतस्य विषये भवतः चिन्तनं न आवश्यकं। किमर्थं? भवान् तु दैवीम् अभिजातः भवान् दैवीम् अभिजातः असि। हे पाण्डव, भवान् दैवीं सम्पत्तिम् अभिमुखी अस्ति। भवता एतद् दैवी संपत्तः एव निर्मितः। दैवी संपत्तीतूनच तू निर्माण झालेला आहेस। तुझ्यामध्ये दैवी संपत आहेच, म्हणून तू याच्याबद्दल विचार करू नको। हे कोणी विचार करावा ज्यांना दैवी संपत नाही, आसुरी संपत आहे, त्यांच्यासाठी मी सांगतोय की जे दैवी संपत ज्यांचं आहे ते त्यांना मोक्ष मिळणार, आणि ज्यांना दैवी आसुरी संपत आहे त्यांच्यासाठी जन्म मरण पुन्हा चालू राहणार, आणि ते सुद्धा त्यांच्या कर्मानुसार त्यांना पुनर्जन्म असणार आहे। अति दैवी संपद विमोक्षाय यानी मोक्ष प्राप्ती भवति। निबंधाया आसुरी निबंधाया इति मता मम मतमिति। मा शुच संपदम दैवीं संपदम विषय मा शुचः केवलं दैवीं संपदमेव अभिजातः। भवान् दैवी संपदः एव दैवी संपद घेऊनच अभिजातः अस्ति। भवान् समुत्पन्नः अस्ति। अतः असि भवसि समुत्पन्नः असि समुत्पन्नः भवसि। असधातोः कर्तरि लट् मध्यम पुरुष एकवचन असि। अस्मि स्वा स्मः असि स्तः स्थ अस्ति स्तः सन्ति। असि मध्यम पुरुष एकवचनं। त्वम् असि इति। भवान् न, त्वम् असि। भवान् अस्ति, त्वम् असि। दैवी संपत्तिम् अभिजातः इति भवान् त्वम् असि। अतः त्वं मा शुच। अत्र व्याकरणविषयः एकः अस्ति। शुचः इति लुङ् लकारः किमर्थम् आगतः तर्हि माङ्गी लुङ् इति सूत्रमस्ति। यत्र मा इति वदामः, मा न इति अर्थेन अस्ति, तर्हि अत्र माङ्ग इति अवा तथा मा इति अव्ययद्वयमस्ति। माङ् इत्युक्ते यदि उपयोगं कुर्मः तर्हि तत्र लुङ् लकारः एव आवश्यकः। पूर्वमपि एकवारं तदा अभवत्। कुत्र मा कर्मफल हेतु मा कर्मफल हेतुभूः तत्रापि अस्ति। अन्यत्र कुत्र किम् उक्तवती? मास्मगमः पार्थ तत्रापि अस्ति। माङ्गी लुङ् इति लुङ् गमः इति लुङ् धातोः लुङ् लकारः। तत्र मा यदि माङ्ग्य इति अव्ययमस्ति तस्य योजनेन लुङ् लकारः करणीयः। माङ्गी लुङ् इति सूत्रमस्ति। अस्तु। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च। दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। अत्र वदति
दैवी भूतसर्गौ इत्युक्ते संसारः लोके मानवसृष्टि भूतसर्ग इत्युक्ते भूतानां सृष्टिः सर्गः इत्युक्ते सृष्टिः तर्हि मानवानां सृष्टिमध्ये द्वौ लोके लोके इत्युक्ते संसारे संसारे अस्मिन् संसारे हे पार्थ अस्मिन् लोके दैवः आसुरः एव च द्वौ भूतसर्गौ भूतसर्ग इत्युक्ते सृष्टी दोन सृष्टी आहेत त्याच्यामध्ये एक दैवी सृष्टी आहे आणि एक आसुरी सृष्टी आहे असे दोन प्रकारची सृष्टी आहे याच्यामध्ये दोन प्रकार आहेत द्वौ भूतसर्गौ इत्युक्ते भूतसर्ग इत्युक्ते समुदाय समुदाय इति अर्थे दोन समुदाय आहेत याच्यामध्ये दोन सृष्टी आहेत म्हणजे दोन समुदाय आहेत एक समुदाय दैवी आहे आणि एक समुदाय आसुरी आहे त्यातलं दैवः विस्तरशः प्रोक्तः मया अत्र कर्मणि प्रयोगः मया प्रोक्तः किं प्रोक्तः दैवः इति मया प्रोक्तः विस्तरशः विस्तारेण तुला यापूर्वी सगळं सत्व दैवविषयी सांगतोय किंतु आसुरविषये अधिकं न उक्तम् एकमेव श्लोक एकेन श्लोकेन उक्तमस्ति किंतु अधिकं वक्तव्यमस्ति अतः हे पार्थ आसुरम् इदानीं शृणु एतावत् मया दैवः विस्तरशः प्रोक्तः अस्ति मया अहम् उक्तवान् दैवी सम्पद्विषये बहुवारं बहुत्र उक्तवान् किन्तु आसुर प्रकृति विषये अधिकं कुत्रापि न उक्तवान् अतः इदानीं तस्य विषये विस्तरेण विस्तरशः वदामि तत् शृणु विस्तरशः वदामि एतस्मिन् जगति द्विविधे प्राणिनां सृष्टिस्तः एका दैवी सृष्टिः यत्र दैवी गुणसम्पन्नाः प्राणिनः अपरा च आसुरी सृष्टिः यत्र राक्षस गुणसम्पन्नाः प्राणिनः सन्ति दैवी सृष्टि पूर्वमेव विस्तरेण निरूपिता हे अर्जुन सम्प्रति त्वं मम वचनात् उच्यमानम् आसुर गुणसम्पन्नस्य निरूपणं शृणु इति अत्र तात्पर्यं दत्तमस्ति इदानीम् एकैकं गुणं वदति कथमस्ति आसुरीं प्रकृति जनाः प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते तर्हि प्रवृत्तिम् इत्युक्ते किं कार्यं करणीयं किं निवृत्तिं किं कार्यं न करणीयं किं कार्यं करणीयं किं कार्यं न करणीयम् इति आसुराः जनाः न विदुः आसुराः जनाः प्रवृत्तिं च निवृत्तिं च न विदुः ते न जानन्ति किं करणीयं किं योग्यं किम् अयोग्यं ते निर्णयं कर्तुम् अशक्तः तेषु शौचं न विद्यते न शौचं न च अपि आचारः न सत्यं तेषु विद्यते तर्हि आसुराः जनाः प्रवृत्तिं च निवृत्तिं च न विदुः विदुः इत्युक्ते न जानन्ति तेषु शौचं न विद्यते शुचिता नास्ति आचारः च न सत्यमपि न ते सत्यही नाही आचारही नाही त्यांना काही काय म्हणायचं त्यांना सदाचार नसतोच त्यांच्यामध्ये सदाचार हा नास्ती त्यांच्यामध्ये काहीच नाही त्यांना काय योग्य काय अयोग्य काही कळतच नाही असुर गुणसंपन्नाः जनाः धर्मे प्रवृत्तिं न जानन्ति अधर्मात् निवृत्तिं च न जानन्ति कायिकं वाचिकं मानसिकं चेति यत् त्रिविधं शौचं तत् तेषु न संभवति शुद्धता कुठेच नसते त्यांचे शारीरिक शुद्धता वाणीमध्ये शुद्धता मनामध्ये शुद्धता कधी नसतेच त्याच्यामध्ये विचित्र विचारच सगळे कायम भरलेले असतात तेषु यथार्थवादित्वम् अपि न भवति म्हणजे किं योग्यमस्ति सत्यं सत्यं नास्ति यथार्थ इत्युक्ते सत्यं म्हणजे जसं आहे तसं त्यांच्यामध्ये नसतं यथार्थवादित्वं यथार्थवादः नास्ति
असत्यमेव अस्ति सर्वं ते किं चिन्तयन्ति असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् तरी असत्यम अप्रतिष्ठम ते जगत आहुः अनीश्वरम अपरस्पर संभूतम किम किम अन्यत् कामहेतुकम ते किं चिन्तयन्ति ते जगत असत्यम अप्रतिष्ठम अनीश्वरम आहुः इत्युक्ते एतावत् यत् यत् सर्वम् उक्तमस्ति मूलब्रह्मतत्त्वमेकं ततः प्रकृतिः प्रकृतेः विस्तारः एतद् यत् सर्वं सर्वं सर्वम् उक्तमस्ति ते वदन्ति एतत् सर्वं झूट् एतत् सर्वं नास्ति एव असत्यमेव तादृशं किमपि नास्ति इति ते वदन्ति म्हणजे परमेश्वराला समुद्रात बुडवा असं आपले एक ज्येष्ठ अभिनेता म्हणायचे श्रीराम लागू तसे त्या प्रकारचे ते म्हणतात ते जगत असत्यम आहे सर्वम ते काय असं काही नाहीये ते असत्यम आहे सगळं म्हणजे हे सगळं खोटं आहे तुम्ही जे बोलताय ते अप्रतिष्ठम त्याला काय असं काही स्थिरता पण नाही अप्रतिष्ठम इत्युक्ते आधार नाही काहीतरी प्रतिष्ठा इथे कुठेतरी आधार वगैरे असला काही नाही म्हणजे आपण म्हणतो की मूल ब्रह्मतत्वमेषा आधारः अधिकरणं सर्वेषां तत एव सर्वम् अहमेव धारयामि अहमेव सर्वं करोमि पंचदश अध्याय उत्तम केला पृथ्वीमध्ये प्रवेश करतो ही आपण बघितले की जी धुलीकणांनी नुसती असलेली पृथ्वी तिला मी धुडीकरण करतो तिला धारण करतो वगैरे सगळं खोटं आहे हो असं ते म्हणतात हे असलं काही नाही त्याला काही कुठे धारणा नाही काही नाही हे सरळ अनिश्वरम तसे कोणीकडे अनियंत्रू रहितम त्याचा नियंत्रण वगैरे काय वगैरे असलं काही नाही हे काही नाहीये काय आहे सगळं फक्त अपरस्पर संभूतम अपरस्पर संभूतम इत्युक्ते अपरः च परः इति अपरस्पर म्हणजे पलीकडचं आणि अलीकडचं ह्याचं दोन्ही अपरस्पराभ्याम संभूतम अपरस्पर संभूतम इत्युक्ते ह्याच्यातून ते त्याच्यातून ते असं जे काही निर्माण झालेलं आपण म्हणतो तसलं काही नाही म्हणजे जे आपण इथे सांख्यांनी जे काही प्रकृती विस्तार वगैरे सांगितलं गुणाकर्ष तत्व की एका गुणातून दुसरा गुण एकातून दुसरी वस्तू तयार होते जे केमिस्ट्रीमध्ये सांगितलंय मूल किम पिरियॉडिक टेबल 108 काहीतरी जे मूळ धातू त्यांच्या मिश्रणातून संयोग आणि मिश्रण कंपाऊंड आणि मिक्सचर्स बनवून वेगवेगळे पदार्थ तयार होतात असलं काही नाही म्हणतात ते एकातून दुसरं काही होत नाही जे काही आहे ते असा एक अर्थ याच्यातून निघतो दुसरा अर्थ असा निघतो की हे फक्त स्त्री पुरुषांच्या मैथुनातून जमलेलं सृष्टी आहे याच्यात वेगळं काही नाही असं कोणी नियंत्रा कोणी सृष्टी कोणी ब्रह्मतत्व असलं काही नाहीये हे सगळं धांदान खोटं आहे हे सगळं फक्त ईव आणि ॲडम त्यांच्या संभोगातून हे सगळे दुसरे सृष्टी निर्माण झालेली आहे स्त्री पुरुष मैथुनात जातम काम हेतुकम किंवा त्यांच्या केवळ काम हेतूनी त्यांना ज्या काही लालसा निर्माण झाल्या त्याच्यातून संभोग होऊन त्याच्यातून ही सगळी सृष्टी निर्माण झाली इति कामनिमित्तकम एतत् सृष्टी बाकी सगळं झूट इति ते वदंती इति ते आहू अनिश्वरम असा एक अर्थ आहे दुसरा अर्थ टिळकांनी जो काय केलाय त्याचा की अपरस्पर संभूतम इत्युक्ते फक्त स्त्री पुरुष मैथुनात जातमिति न तरी यद आदौ अमुक्तवान गुणाकर्ष विचार एका गुणातून दुसरे गुण ते मिक्सचर होत किंवा एका पदार्थातून दुसरा पदार्थ कार्यकारण भाव कुठतरी असतो नवीन जे बनतं त्याच्या आधी कोणीतरी त्याचं कारण असतं त्याच्यातून तो नवीन बनतो म्हणजे जसं दूध आहे दुधातून विरजण लावून ताक बनतं ताकातून दही बनतं दुधातून दही बनतं दह्यातून ताक बनतं त्याच्यातून लोणी बनतं लोणी काय आपोआप येत नाही काहीतरी आधी असतं दूध असतं दुधाच्या आधी गाय असते गाईला चारा असतो त्यातून काही ना काहीतरी कारण असतं त्याच्यातून पुढं सगळं जमत जातं असे जे काही तत्वज्ञान सांगितलेलं आहे सांख्यांनी सांख्यशास्त्रात सांगितलेलं आहे किंवा न्यायशास्त्रात पण सांगितलेलं आहे
की एका पदार्थातून दुसरा पदार्थ तयार होतो. हे जे काही सांगितलंय तसलं काही नाहीये, हे असलं काही नाही, हे सगळं झूट आहे असंच फक्त त्यांचं म्हणणं असतं. असा एक अर्थ घेतलाय, असं टिळकांनी सांगितलंय. आणि टिळकांनीच असंही सांगितलंय की असं सुद्धा लोक म्हणतात की केवळ मैथुनातूनच हे सगळे विश्व निर्माण झालेले आहे, बाकी काही त्याला हेतू बितू काही नाहीये, कुठलाही हेतू बितू काही नाही. म्हणजे चार्वाक तत्वज्ञान जे आहे त्या पद्धतीचं तत्वज्ञान असतं. ते जना वदंती अस्मिन् लोके सत्यार्थ प्रतिपादकाः वेद पुराणादयाः न प्रमाणानी. वेद कोण सांगणार, कोण आहेत ते वेद, असं हे म्हणतात. त्याला काय अर्थ नाहीये हो, ते सगळं झूट आहे. त्याला काय प्रमाण ते मानत नाहीत, काही नाही, ते वेदांनी सांगितलं, सांख्यांनी, सगळं झूट आहे असं म्हणतात. तारतम्ये स्वभावा एव कारणम न तू धर्माधर्म. म्हणजे त्यात धर्म अधर्म वगैरे असलं काही नाही, योग्य अयोग्य वगैरे काही नाहीये. दोन स्त्री पुरुष एकत्र आले त्याचे तारतम्य, काही योग्य अयोग्य असला काही विचार करत नाही. हा स्वभाव आहे, एकत्र येतात आणि नवीन तयार होतं. स्त्री पुरुष द्वंद्वात एव जगदिदम समुत्पन्नम इति कामा एव जगतः उत्पत्तौ कारण. म्हणजे प्रथम काम निर्माण झाला, बाकी काही नाही. हे आपण जे आधी म्हटलं बुद्धी, मग अहंकार, आणि मग त्याच्यानंतर वेगवेगळे 25 तत्व वगैरे असलं काही, ते झूट आहे सगळं. हे फक्त काम दोनांमध्ये निर्माण झाला, पुरुषाला स्त्री आली आणि त्याच्यात काम निर्माण झाला आणि त्यांच्या संयोगातून सगळ्या सृष्टीचं उत्पत्ती कारणं तदेव अस्ति अन्यत् किमपि कारणं नास्ति इति ते वदन्ति. ते जगत असत्यम अप्रतिष्ठम, त्याला कुठलाही आधार नाही. अनिश्वरम, काही ईश्वर वगैरे असलं ब्रह्मतत्व वगैरे काही नाही. अपरस्पर संभूतम, म्हणजे अपर आणि पर, एक आणि दुसरा यांच्या संभोगातून संभूतम एतत् सर्वम काम हेतुकम अस्ति केवलम, कामाच्या हेतूने निर्माण झालं. अन्यत् किमपि नास्ति इति ते आहुः ते वदन्ति. एताम एताम दृष्टिमवष्टभ्य नष्टात्मानोल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः. तादृशाः ये जनाः, तेषां विचारः ईदृशः अस्ति, तेषां दृष्टि ईदृशी अस्ति. एतां दृष्टिम् अवष्टभ्य अवलंब्य तेषां येषाम् आत्मा नष्टः, नष्टस्वभावः, नष्टात्मानः, अल्पबुद्धयः, अल्पबुद्धि येषां ते, स्वल्पविवेकाः, उग्रकर्माणः, क्रूरकर्माणः, ते क्रूर एव, अहिताः, शत्रवः, हित न कुर्वन्ति ते अहिताः, जगतः क्षयाय प्रभवन्ति, ते जगाचा विध्वंस नाश करण्यासाठी ते जन्माला आलेले आहेत. त्यांचा स्वार्थ फक्त त्यांच्या पुढे आहे, त्यांना इतर काही सुचत नाही. तादृशाः सन्ति. अत्र पश्यामः बहुव्रीहि समासः. नष्टात्मानः, अत्र दष्ट आत्मा येषां ते नष्टात्मानः. अत्र यदि वयं पश्यामः नष्टात्मनः चिन्तयन्ति, के चिन्तयन्ति, नष्टः चिन्तयन्ति वा आत्मा चिन्तयन्ति, आत्मानः चिन्तयन्ति, आत्मा चिन्तयन्ति. अन्यपदप्रधानमेव अस्ति. नष्टः आत्मा येषां ते जनाः आत्मा न चिन्तयन्ति, चिन्तयति, नष्टः अपि न चिन्तयति. अतः बहुव्रीहि. अल्पबुद्धयः, अल्पा बुद्धी येषां ते अल्पबुद्धयः. पुनः अत्र विशेषणम् अस्ति. अतः अल्पबुद्धि इति प्रतिपदिकम्, एकवचनम् अल्पबुद्धि, बुद्धिः कविः इव, आणि अल्पबुद्धयः इति बहुवचनं प्रथमा. तर्हि अल्पा बुद्धि येषां ते अल्पबुद्धि. अत्रापि यदि वयं चिन्तयन्ति, अल्पबुद्धयः चिन्तयन्ति वा अल्पबुद्धिः चिन्तयति, ते अल्पं चिन्तयति वा बुद्धि चिन्तयति, बुद्धि न चिन्तयति. यस्य बुद्धिः अल्पा अस्ति सः चिन्तयति. अन्यत् पदम् कर्माणः, उग्रं कर्म येषां ते, उग्रकर्माणः. तर्हि उग्रकर्मन् इति प्रातिपदिकं भवति, उग्रकर्मन्. तर्हि उग्रकर्मा इति प्रथमा एकवचनं भवति. उग्रकर्मा चिन्तयति वा उग्रं चिन्तयति वा कर्म चिन्तयति, कोऽपि न चिन्तयति, उग्रकर्मा चिन्तयति. अहितः न हितः. अत्र पश्यन्तु,
न हिताः अहिताः, हिताः चिन्तयन्ति, अहिताः न चिन्तयन्ति, अतः तत्र तत्पुरुषः तत्र शक्यमस्ति। येषां हितः न हितकारकं चिन्तनं नास्ति ते हिताः चिन्तयन्ति, हिते येषां चिन्तनं हिताः चिन्तयन्ति, अतः तत्र तत्पुरुषः न तत्पुरुषः, अत्र एव भेदः स्पष्टः भवति। दृष्टि तीन प्रत्ययान्त अवष्टभ्य लेप प्रत्ययः बुद्धि क्षयाय तत्र क्षीधातोः अच् प्रत्ययः इति। अस्तु, तर्हि एतत् सर्वं ये जनाः तादृशं ये चिन्तयन्ति, येषां दृष्टिः तादृशः अस्ति, येषां चिन्तनं गतमस्ति एवं स्वस्वभावः एव गतः, चिन्तनमेव नास्ति, ते केवलं तेषां प्रभावः ते उद्भवन्ति, कल्पन्ते, वर्तन्ते। किमर्थं वर्तन्ते? क्षयाय एव कल्पन्ते, क्षयासाठी त्यांचा त्यांचा परिणाम क्षयामध्येच होतो. कस्य क्षय? जगतः क्षयाय, जगतः नाशाय एव। नष्टस्वभावः मंदमतयः च, मंदबुद्धी मती ज्यांची मंद आहे, मंदमतयाच ते जनाः इमां दृष्टिम अवलंब्य, ही दृष्टी स्वीकारून क्रूरे कार्ये आसक्ताः, अहित कार्य आसक्ताः, अहिताः, हित न करणारे अहिताः, तादृशाः जनाः शत्रवः सन्तः, शत्रु असून जगतः नाशाय प्रवर्तन्ते, नाशमेव कुर्वन्ति। कामाश्रित्य काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। दुष्पुरं कामं, दुष्पुरम इत्युक्ते पूर्णं यस्य अशक्यं, म्हणजे कधीही न संपणारं, पूर्ण कदाही न होणारं, दुष्पुरं कामम्। अत्र काम इति अस्ति, तस्य विशेषणं द्वितीया विभक्ती असते। आता दुष्पुरम काम म्हणजे कामपूर्ती कदाही होत नाही, इच्छा इच्छा कदापि पूर्णा न भवति, आवश्यकम आवश्यकम, तरी दुष्पुरम कामम आश्रित्य म्हणजे असं कधी पूर्ण न होणारं काम स्वीकरून दंभमान मदान्विताः, दंभमान मदान्विताः, दंभश्च मानश्च मदश्च, दंभमान मदाः इति द्वंद्व समासः। दंभ आहे म्हणजे ढोंग आहे, मान आहे, आणि मद गर्व आहे, अशांनी असा इति द्वंद्व, आणि दंभ मान मदैः अन्विताः इति तृतीया तत्पुरुषः। ते अन्विताः, ते संबंधिताः, कैः संबंधिताः? दंभ मान आणि यांनी संबंधित असलेले ते मोहात अविवेकात असद्ग्राहान दृढनिश्चयान गृहीत्वा, असद्ग्राहान म्हणजे दुष्ट निश्चय, दृढ न दुष्ट म्हणजे असत, असद्ग्राह, असद्ग्राहान, असद्ग्राह, असद्ग्राहान अगृहीत्वा स्वीकृत्य अशुचिव्रताः अशुद्ध कर्माणः प्रवर्तन्ते, प्रवृत्ताः भवन्ति। ते हि दंभादिभिः समन्विताः गर्हितं व्रतं चरन्तः च अमितं विषयाभिलाषम् आश्रित्य, अमितं यस्य किं सीमा एव नास्ति, विषयाभिलाषा त्याला मर्यादाच नाही, अमर्यादम विषयाभिलाषम आश्रित्य अनर्थकारान् निर्णयान् विधाय जगतः नाशाय प्रवर्तन्ते। ते सगळे जगाच्या नाशालाच
कारणीभूत आहेत. ते कारण त्यांना गर्व आहे, जे अयोग्य गोष्टी करण्यामध्येच ते सतत मग्न आहेत, त्यांना सतत विषयाभिलाषा कायम त्याची समाप्त न होणारी आहे, त्याचाच आश्रय करून ते जे अयोग्य सगळं अयोग्य करण्याचेच निर्णय करून ते सगळ्या जगाच्या नाशालाच एव कारणीभूत होतात. चिंतामपरिमेयांच प्रलयांतामुपाश्रिताः कामोपभोग परमा एतावदिति निश्चिताः आशापाशशतैर्बद्धः कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्. अत्र पुनः अधिकं तस्य वर्णनम् अस्ति. आशापाशशतैः बद्धाः. आशापाशशतैः, शतैः आशा एव पाशः, म्हणजे आशा असणं तो पाश आहे, म्हणजे बंधन आहे. आशा ज्याचं बंधन आहे, आशापाशः. आणि आशापाशानां शतानि, आशापाश शतानि, षष्ठी तत्पुरुष. आणि तैही म्हणजे आशा असलेली बंध, काहीतरी कायम काम इच्छा, त्याची आशा म्हणजे इच्छा या अर्थाने, दोन्ही अर्थाने घेतलेलं आहे तिथं. आशानाम मनुष्याणाम काचिद आश्चर्य शृंखला यया बद्धा प्रधावंती मुक्तास तिष्ठन्ति पंकुवत इति अपि एकम सुभाषितम् अस्ति. तस्य अर्थः कहा की माणसाला काहीतरी आशा असेल, त्या साखळीने जो बांधलेला आहे तो धावत शकतो, आणि त्याला त्या साखळीने जो बांधलेला नाही तो, त्याला काही करायची इच्छाच उरत नाही, तो स्थिर राहतो, तो काही करत नाही, तो पळत नाही. म्हणजे अशी आश्चर्यकारक शृंखला आहे, असा तो सुभाषित आहे. इथे आशा याचा विरुद्ध अर्थ, थोडा वेगळा अर्थ घेतलाय. आशा म्हणजे काहीतरी करण्याची इच्छा, हा चांगला अर्थ पण होऊ शकतो. आणि इथे आशा म्हणजे सर्व संकल्प, म्हणजे आसक्तीने अशा शत आसक्तीने बांधलेले, म्हणजे मला माझं सगळं साम्राज्य व्हावं, माझे सगळे करोडोचं माझं संपत्ती व्हावी, उत्तम सगळी घरं व्हावी, त्यासाठी सतत त्याचाच विचार करत राहतो, त्याच्यासाठी भ्रष्टाचार करतो, भ्रष्टाचार करून संपत्ती मिळवतो. हे सगळं जे काय आहे ते असे शतम शेकडो आशापाशांनी बांधलेला जो आहे, आशापाश शतैही ते बद्धाः बांधलेले, काम क्रोध परायणा, कामश्च क्रोधस्य, काम क्रोधौ, परम अयनम परायणम, म्हणजे एकमेव मार्ग, परमेव अयनम इत्युक्ते मार्ग, त्याचा एकमेव मार्ग तो आहे, म्हणजे तेच एक निश्चित आहे. काम आणि क्रोध हेच फक्त ज्यांचं निश्चित आहे. काम क्रोधौ परायणम येषाम ते काम क्रोध परायणाः. ज्यांना काम आणि क्रोध हा एकमेव मार्ग फक्त माहिती आहे, बाकी काही नाही, त्याचं लक्ष सतत कामात आणि क्रोधात असतं. कामभोगार्थम, काम भोगाय इदम काम भोगार्थम, हे सगळे काम भोग करण्यासाठीच. अर्थसंचयान, अर्थानां संचयाः, अर्थसंचयान कुर्वन्ति, म्हणजे धनसंग्रह, धनसंग्रहम ते कुर्वन्ति केवलम. किमर्थम? कामभोगार्थम अन्यायेन, पुन्हा संचयान करो ना, चांगल्या मार्गाने चांगलं मिळत असेल तर त्याचा काही विरोध नाहीये, पण अन्यायेनं दुसऱ्यांची, आपले लाडके संजय राऊत त्यांनी काय केलं, त्याच्यासाठी जे महिनाभर पाहुणचार घेऊन आले, त्यांनी काय केलं, स्वतःच्या फायद्यासाठी लोकांच्या गोळा केल्या, स्वतःच्या अर्थसंचयनासाठी, अर्थसंचयान, अन्यायेनं लोकांचा हडप करून, अन्यायेन अर्थसंचयान. किमर्थम? स्वस्य कामभोगार्थम इहन्ते वांछन्ति, ते इच्छा कुर्वन्ति. तरी श्लोकद्वयस्य अन्वयं पश्यामः चेत् अपरिमेयां प्रलयांतां चिंतां च उपाश्रिताः. अपरिमेयां, जैसे परिमेय नास्ति इत्युक्ते सीमा नास्ति, अमर्याद, परिमातुम् अशक्याम् अपरिमेयां,
न परिमेया अपरिमेया प्रलयांत प्रलयांत यस्याचा प्रलयांताः म्हणजे शेवटी ज्यांची काय म्हणायचं हे नाहीये चिंता अतीव चिंता अपरिमेयाम चिंता हे ज्यांना कायम चिंतेतच व्यग्र आहेत आलोचनामपि उपाश्रिता म्हणजे कायम काही ना काहीतरी मिळावं याच्या चिंतेतच जे कायम असतात अपरिमेयाम चिंता ज्याला मर्यादाच नाही चिंतेला आणि ज्याचा अंत शेवटी प्रलयातच आहे म्हणजे विनाशकारीच आहे शेवटी मरणांताम मरण येईपर्यंत प्रलयांत पर्यंतम ज्यांची चिंता संपतच नाही अमर्याद अशा चिंतेने उपाश्रिता म्हणजे अवलंबिता अशा चिंतेने अवलंबिता एकम विशेषण भवत कामोपभोग परमाहा म्हणजे काम आणि उपभोग कामोपभोग तत्र कामानाम उपभोग कामोपभोग आणि कामोपभोग एव परमा येशाम ते कामोपभोग परमा हे सगळे काम इथे इच्छा त्यांचा उपभोग घेण्यामध्ये ज्यांचं फक्त रमलेले आहेत अशी सगळी विशेषणं दिली आहेत काय काय अपरिमेयाम प्रलयांताम चिंताम च उपाश्रिता कामोपभोग परमाहा एतावत इति निश्चिता एतावत म्हणजे इतकं त्यांनी निश्चित केलं आहे हेच निश्चित केलेलं आहे काय निश्चित केलंय की कायमस्वरूपी चिंता वर आश्रय घेऊन काम आणि भोगच फक्त स्वीकारायचं हेच ज्यांनी निश्चित केलेलं आहे इयत इति निश्चिता हेच फक्त आहे असं ज्यांनी निश्चित केलं आहे आशापाश शतैः बद्धाः कामक्रोधपरायणाः किं कुर्वन्ति कामभोगार्थम कामभोगार्थम ते किं कुर्वन्ति अन्यायेन अर्थसंचयान इहन्ते इहन्ते म्हणजे इच्छन्ति वांछन्ति इच्छन्ति म्हणजे अर्थसंचय करण्यासाठी इच्छितात अन्यायेनं अर्थसंचयन करण्यासाठी ते इच्छितात कोण ही सगळी विशेषणं सांगितलेली ज्यांना अमर्याद चिंतेने ग्रासलेले आहेत आणि जिचा अंत शेवटी एंडलाच आहे म्हणजे मृत्यूनंतरच अन्य आहे अशा चिंतेने ती कधीच न संपणारी अशा चिंतेने आश्रित असलेले आणि हे सगळे काम आणि क्रोधामध्येच मग्न असलेले आशापाशाने असंख्य बांधले गेलेले असेच लोक हे धनसंचय करण्याची इच्छा करतात पुन्हा अग्रे किमस्ति तेषां चिंतनं कीदृशमस्ति इदम अद्य मया लब्धम इमं प्राप्स्ये मनोरथम इदम अस्ति इदमपि मे भविष्यति पुनर्धनम असौ मया हतः शत्रुः अनिश्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखे आढ्यो विजनवान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञान विमोहिताः अनेक चित्त विभ्रांता मोहजाल समावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु चौ अत्र अनन्तरं तेषां किं किं भवति इति विषये चतुर्षु श्लोकेषु उक्तमस्ति अत्र बहूनि वाक्यानि सन्ति एकैकं पश्यामः एतस्य अन्तिमं यदि वयं अन्वयं पश्यामः प्रथमं तेन ज्ञातुं शक्नुमः अद्य इदं मया लब्धम अद्य मया लब्धम मी आज हे मिळवलेलं आहे इमं मनोरथम प्राप्स्ये म्हणजे हा मनोरथ करतो हे मी मिळवलंय आणि हे मला मिळवायचंय इमं मनोरथम प्राप्स्ये हे मी मिळवलेलं आहे आणि हे मी मिळवणार आहे असं इदम अद्य मया लब्ध हे मी आज प्राप्त करून घेतलं आहे आणि हे मिळवण्याची इच्छा करतो करून घेईन प्राप्त करून घेईन इदम अद्य मया लब्धम इमं प्राप्स्ये मनोरथम मनोरथम असते इदम प्राप्स्ये असं मी चिंतनं करतो इदम धनम अस्ति
इदमपि मे पुन्हा भविष्यती, माझ्याकडे एवढं धन तर आहेच आणि अजून ह्याच्यामध्ये येईल. असौ शत्रू मया हतः, हा शत्रू मी, माझा हा शत्रू, असौ म्हणजे अयम इति अर्थ. अयम शत्रू मया हतः, मी याचं हनन केलेलं आहे. अपरानपि हनिष्ये, आणि इतरांचा सुद्धा मी नाश करीन. असं जे आहे आणि पुन्हा अधिक करीन, जे आहे आणि अधिक करीन. जसं हे मी आज मिळवलंय, पण मी अनेक अजून मिळवण्याची इच्छा करतो. हे मी भविष्यात मिळवीन. हा शत्रू मी नष्ट केलाय आणि मी जे उरलेले शत्रूंना पण नष्ट करीन. अहम ईश्वर, मीच भोगी आहे. मीच ईश्वर आहे, दुसरं कोणी नाही. मीच सगळ्यांचा बाप आहे. अहम भोगी, अहम भोगी, अहम ईश्वर, अहम भोगी, मीच भोगणारा संपूर्ण. अहम सिद्ध, मीच सगळं घेण्यासाठी तयार. अहम बलवान, मीच बलवान आहे जगात. अहम सुखी, आड्य, अभिमान, आड्य. अभिजनवान अस्मी, आड्य अभिजनवान अस्मी, म्हणजे सगळं काही मिळवलेला, वैभव वगैरे सगळं. धनी, आढ्य म्हणजे धनी, धनवान, सगळ्यात धनवान. अभिजनवान अस्मी, सगळ्यात जे धन मिळवणारा. अभिजनवान म्हणजे उत्तम कुलजात, उत्तम कुलातून जन्मलेला, म्हणजे माझं सगळं ग्रेट. आम ग्रेट. मया सदृश अन्य कह असती, माझ्यासारखा दुसरा कोण आहे. यक्षे, म्हणजे मी यज्ञ करीन, मी काय करायचं ते करीन. आणि दास्यामी, मी दान करीन. मोदिश्च इति चिंतयंत, म्हणजे मीच सगळ्यांना आनंदित होईन, मीच सगळ्यांना काय माझ्या इच्छेला आलं तर मी देईन, मीच सगळं करीन, मीच सर्व हर्ष प्राप्त करीन, मीच यज्ञ करीन, मीच देईन. म्हणजे सगळं मी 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 मी, हम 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 इति अहम भाव सर्वत्र इति चिंतयंत, असा ज्यांचा विचार असतो. अज्ञान विमोहित, अज्ञानेन विमोहिता, त्यांचं अज्ञान आहे आणि अज्ञानाने ते विमोहित झालेले आहेत, मोहित झालेले आहेत. ते अनेक चित्त विभ्रांता, म्हणजे अनेक विषयकम चित्तम अनेक चित्तम, अनेक चित्तेन विभ्रांता, सगळ्या गोष्टींचं चिंतन करण्यामध्येच त्यांचं भ्रमित झालेले आहे. मोहजाल समावृता, मोह एव जालम मोहजालम, मोहजालेन समावृत, मोहजालाने अडकवलेले. कामभोगेषु प्रसक्ता, सर्व कामभोग करण्यामध्येच प्रसक्त, गुंतलेले. अशुचौ, अपवित्र, नरके पतंती, म्हणजे मुख्य वाक्यम किमस्ति, पतंती क्रियापदम, नरके पतंती, नरकामध्ये पडतात. कोण नरकामध्ये पडतात? चिंतयंत, अशा प्रकारे चिंतनम करणारे. कीदृशम चिंतनम, तरी ते सर्वम ईदृशम चिंतनम ये कुर्वन्ति ते नरके पतंती, असा सगळ्याचा अर्थ. ते ही इदम धनम मया अद्य प्राप्तमिति, तच्च धनम अचिरादेव प्राप्स्यामि इति, इदम धनम इदानीम अस्ति इति, तच्च धनम मम अचिरादेव भविष्यति, अचिरात म्हणजे विनाविलंबेन भविष्यति. शत्रुम इमम अद्य मारितवान, अन्यानपि शत्रून् अचिरादेव मारयिष्यामि इति. अहमेव लोकस्य नियामकः, मीच ईश्वर, अन्य नियमकः नास्ति इति. अहम सर्वैः सुखसाधनैः उपेतः इति. अहम कृतकृत्यः, मी सगळं केलेलं. अहमेव बलवान सुखी च इति. अहम धनिकः इति. अहम सत्कुलजातः, मम कुलमेव उत्तमम्. एतादृशस्य मम अन्यः सदृशः नास्ति इति. अहम यज्ञं करिष्यामि इति, अहम दानं करिष्यामि इति, अहम संतोषं प्राप्स्यामि इति च स्वच्छंदं कथयन्तः अविवेकेन भ्रांताः नाना विषयेषु मनसा संचारात् मूढाः रागरूपचालेन आवृत्ताः विषयोपभोगे आसक्ताः च अनर्थकारिणी नरके पतंती. त्यांचं काय होतं ते सांगितलं. अग्रे
अस्तु समयः तु जातः अत्र एव स्थगयामः एतेषामेव अग्रे अपि वर्णनमस्ति त्यांना मी काय करतो हे परत त्यांनी सांगितलं पण त्याला श्लोकत्रयमस्ति अधिकः समयः आवश्यकः तत्र एव एतत् सर्वं समापनं भवति अस्तु तर्हि अत्र स्थगयामः अग्रे अग्रे सोमवासरे अग्रिमे श्लोके पश्यामः अस्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः महोदय धन्यवाद अलोलुपत्वम म्हणजे काय? अलोलुप्त्वम म्हणजे लोलुप्तम म्हणजे तिथे हे झालेले काय संग झालेले लिप्त झालेले अलोलुप्त म्हणजे कुठेही लिप्त होत नाही आसक्ती राहत नाही अलिप्त राहतात